श्री राधा कृष्ण पादान् सहगणा ललिता श्री विशाखान्वितांश्च नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवाद पाश्चात्य देशतारिणे नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरदिशे नमः। पंचतत्वात्मकं कृष्णं भक्तरूपस्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्तशक्तिकम्। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत श्री राधा कांत नमोस्तुते। तप्त कांचन गौरांगी श्री राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। Hare Krishna. So today we'll be reciting a number of prayers and we'll be conclude with the Hare Krishna Mahamantra Sankirtan. Right? We'll start with this song, which is a Vaishnava Bhajan, glorifying the auspicious days like Ekadashi and Janmashtami. And what should a devotee do? What should be the mood of a devotee? So I'll quickly share the screen. This song, Shuddha Bhakata Charana Renu. Shuddha Bhakata Charana Renu Bhajana Anukula Bhakata Seva Parama Siddhi Premalati Karamula Bhakata Seva Parama Siddhi Premalati Karamula माधवतिथि भक्ति जनानी जेठाने पालन कोरी कृष्ण बसती बसाती भोली परम आधरे बोरी गौर आमार जैसा बस्ताने कोरलो ब्रह्मण रंगे से सबस्तान हेरिबो आमी प्रणय भगत संगे मृदंग भाद्य शूनिते मना अबसार सदा जाचे गौर विहिता कीर्तन शूनि आनंदे हृदय नाचे शुद्ध भक्त चरण रेणु भजन अनुकूल जुगल मूर्ति देखिया मोरा परमानंद होया प्रसाद सेवा कोरीते होया सकल प्रपंच जाया जेदीन गृहे बाजना देखी गृहे ते गोलोक बाया चरण सीधु देखिया गंगा सुका सीमा पाया तुलसी देखी जुरया प्राण माधव तोषणी जानी गौरा प्रिया शाखा सेवने जीवन सार्थक मानी भक्ति विनोद कृष्ण भजने अनुकूल पाया जा
प्रतिदिवसे परम सुखे स्वीकार करो एताः शुद्ध भक्त चरण रेणु भजन अनुकूल शुद्ध भक्त चरण रेणु भजन अनुकूल शुद्ध भक्त चरण रेणु भजन अनुकूल भक्त सेवा परमा सिद्धि प्रेमलति करमूला भक्त सेवा परम सिद्धि प्रेमलति करमूला हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे शुद्ध भगत चरण रेणु भजन अनुकूल. Hare Krishna. So now we'll do one round of chanting. So request all the devotees to get your japa mala. So this is the Yuga Dharma for this age of Kali. Harer Nama Iva Kevalam. Kalo Nastyeva Gati Ranyata. In this age of Kali, apart from the chanting of the Hare Krishna Mahamantra, the chanting of the Hare Krishna Mahamantra, the chanting of the Hare Krishna Mahamantra, there is no other way for perfection of the human form of life. Yeah. So we'll chant one round of Hare Krishna Mahamantra. Namo Vishnu Padhaya Krishna Preshthaya Bhutale Srimate Bhakti Vedanta Swami Niti Namine Namaste Saraswate Deve Gauravani Pracharine Nirvisesha Shunyavadi Paschatya Desha Tarine Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhar Shri Vasadi Gaura Bhakta Vrinda Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare Hare Ram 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 Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna Krishna Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare Hare
Hare Krishna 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 Hare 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 Ram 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 Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare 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 Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare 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 Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare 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 Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare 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 Ram Hare Hare Krishna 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 Hare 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 Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare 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 Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Hare Hare Krishna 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 Hare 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 Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare Hare Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna. Now we'll read from Srila Prabhupada Lilamrta. So we are on chapter number 19, where Srila Prabhupada is actually recollecting while he is preaching at the lower east side street to people who are very, very new. They don't know who Krishna is. They've just found this Jagannath, Baladev and Subhadra deity
and they don't know who they are. They don't know who is Hanuman. They're asking, if Hanuman is a cat or something like that, right? So they have no idea who is Hanuman, who is Krishna. And Srila Prabhupada is recollecting about his own father. He was recollecting how his father used to invite sadhus to his house. And when the sadhus came, used to feed them nice prasadam. And at the end of the satsang, he used to pray to the sadhus. He used to request the sadhus to bless that his little son, Abhay Charan, becomes a pure devotee of Srimati Radharani. So this was how Srila Prabhupada was recollecting how his father used to do it very regularly. So let's continue to read from Srila Prabhupada's Lilamrta. Okay, so we are continuing to read from chapter 19. Every day we are reading at 4 p.m. So if you would like to join, then you could ping me on my number, and then I can share the link with you. Every day 4 p.m. Indian Standard Time, we are reading Srila Prabhupada's Lilamrta. And then we are also chanting one round of Hare Krishna Mahamantra. And then doing the Damodar Ashtakam and Deepdan, and followed by the Hare Krishna Mahamantra Sankirtan. So it's just a 40 minutes meeting. That's what we do. Okay, so we are continuing to read here. One night, he told how he had met his spiritual master. So Srila Prabhupada is actually mentioning to his new disciples. They're not even disciples. They've just come to attend his Monday, Wednesday, and Friday classes that he's taking 3 times a week. So he is actually telling them about his spiritual master. He's telling them about his father, what he used to do, so that they get some understanding of how the life in India was, how the children were grown in India, right? So he's mentioning how one night he told how he had met his spiritual master, Srila Bhaktisiddhanta Saraswati Thakur. He told how he had begun his own chemical business, but had left home, and in 1959 had taken sannyas. The boys were interested. These boys are the new people who have just come to attend Srila Prabhupada's class. They have no idea, right, about anything, about Bhagavad Gita, Bhagavatam, nothing. So Srila Prabhupada is telling them some interesting pastimes so as to get them interested in Krishna consciousness. The boys were interested, but so ignorant of the things Prabhupada was talking about, that at the mention of a word like mridanga or sannyasa, they would have to ask what it meant. And he would go on conversational tangents, describing Indian spices, Indian drums, even Indian women. So we see here that Srila Prabhupada has to basically describe everything, every word of what he's speaking. What is a mridanga? Who is a sannyasi? What are Indian spices, etc. And whatever he spoke about, he would eventually shine upon it the light of the Shastra. Right? We also saw how Srila Prabhupada was teaching Sanskrit to some of those Westerners who had actually been to India and they were interested in learning Sanskrit. So Srila Prabhupada taught them Sanskrit, but the main purpose was to teach them Bhagavad Gita verses. Srila Prabhupada taught them Sanskrit using the Bhagavad Gita verses. So everything Srila Prabhupada did was always in the light of the Shastra. He did not ration out such talk, but gave it out abundantly by the hour, day after day, as long as there was a real live inquirer. So what Srila Prabhupada wanted was just a person who was interested in hearing, who was interested in inquiring about Krishna consciousness and was willing to hear about Krishna consciousness. At noon, the front room became a dining hall, and in the evenings, a place of intimate worship. Prabhupada had kept the room with its 12-foot square, hardwood parquet floor, clean and bare. The solitary coffee table against the wall, between the 2 courtyard windows, was the only furniture. Daily at noon, a dozen men were now taking lunch here with him. The meal was cooked by Keith, who spent the whole morning in the kitchen. So there was only one person, right, who actually asked Srila Prabhupada, Prabhupada, can I help you in any way? And Srila Prabhupada was so enamored by Keith. He was the first initiated disciple also, Kirtanananda Swami, in the Western world. Of course, in India, it was Acharya Prabhakar. In the Western world, Kirtanananda Swami, he actually assisted Srila Prabhupada in cooking. He was the first person who even asked Srila Prabhupada, Prabhupada, do I help you in any way? And Srila Prabhupada engaged him in cooking. He taught him how to cook in the 3-tier cooker, right? We saw how Shruta Kirti Prabhu was explaining the other day, how Srila Prabhupada used to cook dal in one tier, the rice in another tier, and the vegetables in the other tier. The 3-tiered cooker in which Srila Prabhupada used to cook. Jagat Guru Srila Prabhupada ki jai, Srila Prabhupada Lilamrta ki jai. So we'll continue reading from Srila Prabhupada Lilamrta tomorrow. So we see how Srila Prabhupada was sacrificing so much
right? He was preaching, he was cleaning, he was establishing the altar also, he was doing kirtan, he was explaining every word of what he is preaching to the Western disciples, and at the same time, he cooked the entire prasadam, and then he also distributed it personally. And he had only one person who was willing to help after about a year of being in the Western world. So this is the sacrifice of Srila Prabhupada. So Srila Prabhupada actually wanted that the Harinam Sankirtan has to go on, and therefore he also encouraged Western instruments also to be included. As long as the hippies, right, most of the people who were joining this katha were hippies, who were interested in playing musical instruments, were interested in music. So Prabhupada even allowed musical instruments to be included as long as the Hare Krishna Mahamantra, the Harinam Sankirtan was chanted. So this was the mood of Srila Prabhupada. Yare deke tare kahe Krishna Upadesh. Anyone he met, he was just preaching the message of Krishna consciousness. Jagat Guru Srila Prabhupada ki jai. Okay, so the next program in as per the schedule is Damodar Lila Katha. Right? So I was just mentioning in the beginning of the session how today there's a double dhamaka. Why? Because it is the most auspicious Kartik month, which is the month of Srimati Radharani, who is the embodiment of mercy, who is the embodiment of compassion, who is ready to give us Krishna Prema. Only if you have the sincere desire to serve and please Guru and Gauranga. And also today is Rama Ekadashi, which is the most auspicious Ekadashi Tithi, is the most favorite day of Lord Hari, also falling in the month of Kartik or Damodar. It's also called the month of Radharani. Why? Because Kartik, the name Kartika, is the name of Srimati Radharani. Because Kartika is the Kartika refers to Srimati Radharani because she is the daughter of Kirtida Devi. Right? Her mother's name is Kirtida. That is why another name of Srimati Radharani is Kartika. So in this month of Kartika, which is the month of Radharani, it is the auspicious day of Rama Ekadashi, which is the most favorite day of Lord Hari. So together we are going to get the ultimate blessings, the double dhamaka blessings of Shri Shri Radha Damodar. So in this mood and consciousness, for my own purification and for the pleasure of Shri Shri Guru Gauranga and all the Vaishnavas, I would like to narrate the Damodar Lila Katha. Of course, we've heard it many times. We actually say this Katha, we hear this Katha almost all the 30 days of the month. And for so many years, yet there is so much bliss and it is so wonderful to hear and speak this Damodar Lila, right? It all happened on the day of Diwali, right? On the Deepavali day, Yashoda Maya goes and checks Krishna. What is Krishna doing? Krishna is nicely sleeping. And Yashoda Maya thinks, today is Deepavali, I will make nice sweets for Krishna. So she goes and places this milk in the gas stove. Right? This milk is not ordinary milk. This milk, it is said that Nanda Maharaj has got 900,000 cows. Out of that, 1,000 specific cows have been taken and they are fed with special grass. Right? And out of that, 100 cows are taken and they are fed only the milk of those 1,000 cows. Right? They are only fed milk. And out of those 100 cows, specific cows are identified. And that milk from those specific rich Padmagandha cows, that milk is taken especially for Krishna by Yashoda Maya. Because Yashoda Maya was thinking, why is my Lala going to neighbors' houses and eating the butter? Let me take the best of the milk. And she was not allowing any of her servants to do this churning of buttermilk to get the butter. Because Mother Yashoda wanted the best for Krishna. And she knew that she can only make the best butter for Krishna. So she's kept the milk on the gas stove and then she's gone and sat down and then she's churning the buttermilk to get nice butter for Krishna. In this way, what happens? Krishna gets up in the morning and then he just wipes his eyes. He comes down and then he sees Mother Yashoda is churning buttermilk. And he comes to Mother Yashoda and says, and he wants to drink Mother Yashoda's milk. So Mother Yashoda gently picks up Krishna and starts feeding Krishna. At that time, what happens? The milk is on the gas stove, right? The milk is thinking, and Krishna nicely drinks milk and he's satisfied, but still he doesn't want to leave Mother Yashoda, right? He just wants to tag on to Mother Yashoda, right? And Mother Yashoda also just cuddles him and holds him closely tight like that. But the milk in the spiritual world, every object, right, has consciousness.
So the milk that is there in the gas stove is thinking, oh, what is the use of me? My mother Yashoda is feeding Krishna milk. What is the use of me? Like Krishna is not going to consume me. So what is the use of me living? Let me commit suicide. Let me jump into the fire and commit suicide. In this way, the milk wants to overboil and fall into the fire. Mother Yashoda is thinking, oh, I got the best of the milk to make nice sweets for my little Lala. But what is this? The milk is boiling. So for the pleasure of Krishna, for making nice sweets for Krishna, she wants to save the milk. So she places Krishna down and she rushes to the kitchen to switch off the gas stove so as to save the milk from overboiling and falling into the fire. What happens to our Krishna? Krishna, Ananyas Chintayanto Mam Yejana Paryupasate. Krishna wants exclusive attention. Krishna wants exclusive devotion. Right? Krishna thinks, oh Maya, you're giving more importance to the milk. Let me teach you a lesson today. What happened? That by the time Mother Yashoda could come, the butter is already like a lot of butter. Mother Yashoda already prepared. So he throws away the butter, pushes away the buttermilk. So the whole hall is filled with buttermilk. And then he takes this pot of butter in his hand, and then he sees, oh, Maya can come anytime. Let me go and hide, because Maya will know that it is me who's committed all this mischief. And then what Kana does, he picks up the butter and he runs out. On the outskirts, on the courtyard, there is this motor. Okay, so he goes and sits on top of the motor and he starts eating the butter. And then he sees there are monkeys. So he calls all the monkeys, come, I'll feed you butter. And all the monkeys surround Krishna. And in this way, he's feeding them butter. It is said that when Lord Krishna appeared as Lord Ram in Treta Yuga, the monkeys actually, the Vanara Sena actually helped Lord Ram to cross over and to go to Lanka and retrieve Mother Sita. And that point in time, Lord Ram could not actually reciprocate with the Vanaras. So in this life, when Krishna has come in his original Krishna's to Bhagavan Swayam, in his original form of the Supreme Personality of Godhead, he's actually feeding the monkeys. Right? So he's feeding the monkeys, and the monkeys are so happy to receive this butter from Krishna. Right? It is said that when Lord Ram appeared, right, the sages of the Dandakaranya forest, they wanted to enjoy, they saw Sita serving Lord Ram very nicely, and they also wanted to serve Lord Ram in this Madhurya mood. And Lord Ram said that I will reincarnate in my next avatar. That time I will satisfy your desires. And Lord Ram also wanted to have friends. Right? Whenever Lord Ram used to, open his hand for, hugging his devotees in the mood of Sakhi Rasa, right? Hanumanji would, fall flat out of the ground. And similarly, Sugriva will fall flat on the ground. And Lord Ram was thinking, oh, I don't have friends. Will I not have friends whom I can enjoy nice Sakya Bhag with? And in this way, this desire of Lord Ram was fulfilled when he actually came as Krishna. So these two desires of Sakya Rasa and Madhurya Rasa, both were fulfilled when Lord appeared as Krishna. So in this way, he was feeding butter to the monkeys. Then what happened? Mother Yashoda is coming out and she's saying, oh my God, what is this? The buttermilk is all around the place. It's just falling. And then she's seeing that there are footprints, right? The butter is also spread and Krishna has just ran across on top, right? So there are footprints of Krishna. So Mother Yashoda knows this boy is becoming very naughty. Today I'm going to teach him a lesson. She picks up a stick and then she follows the footprints to find out where Krishna is. And then she goes out and she sees that Krishna is nicely feeding butter to the monkeys sitting on the motor. And then the monkeys are happily, eating the butter. And they see, like Krishna is the back is facing towards Yashoda Maya. She's walking like this, and the monkeys are seeing, and the monkeys like surrender like this, and then they do the expressionless, and then they just they are stunned, right? And then Krishna is wondering what happened to the monkeys. Were eating the butter so nicely. What happened to them? And then he turns around and he sees, oh, Mother Yashoda. He jumps down the motor. He starts running. Mother Yashoda runs behind him, right? Krishna is a small little boy. He's able to run very fast. Mother Yashoda is very heavy and bulky. And
she tries to run and catch Kana, like that, right? And she's also having a stick in her hand, and she's running behind him, and Krishna is so afraid, right? The whole world is afraid of Lord Sri Krishna, right? And that Krishna is afraid of Mother Yashoda, right? How is this? Is Krishna acting? Because Krishna is the Supreme Personality of Godhead. Is he acting that he is afraid of Mother Yashoda? No. It is said that in order to have this loving exchange of Madhurya Rasa, Sakya Rasa, Vatsalya Rasa, like that, Yoga Maya actually covers the position, the Aishwarya Bhava, that Krishna also does not remember that he is the Supreme Personality of Godhead. And Mother Yashoda also, like many times Mother Yashoda saw the entire universe in Krishna's mouth. Every time she sees, she is bewildered, she falls down unconscious. And then again Yoga Maya covers, puts this layer of curtain, so that Yashoda Maya and Krishna, they have this loving reciprocation and enjoy this Vatsalya Bhava. Yeah, so Krishna is actually afraid. Krishna, the tears are flowing from his eyes, and this mascara and kajal that Mother Yashoda has put for Krishna is all over his face, and he's rubbing his eyes like this. So in this way, Krishna is running and crying. And what happens? Mother Yashoda runs behind him. She's panting. She is not able to catch Krishna. And then what happens? There are nice flowers in the head of Yashoda Maya, right? She's around nice flowers. The flowers are thinking, right? Like I said, milk is conscious. The flower is conscious. The flower is thinking, oh my God, this Lord Krishna is the Supreme Personality of Godhead. He is running away in fear from Mother Yashoda. Our place is not in the head of Mother Yashoda. Our place is actually at the lotus feet of Yashoda Maya. In this way, the flowers fall down and they fall at the lotus feet of Yashoda Maya. In this way, Yashoda Maya is also running and Krishna is also running. And then Krishna sees this so much of effort by Mother Yashoda, and he thinks, oh, Maya is so tired. Let me get caught. Right? It's only by the mercy of the Supreme Personality of Godhead, Lord Sri Krishna himself, that one is able to catch Krishna, one is able to bind Krishna. Otherwise, by our own endeavor, we cannot bind Krishna. Even Mother Yashoda could not. Right? So finally, Krishna agreed to be caught. But this was only half the battle won. Right? Mother Yashoda is now thinking, oh, my Krishna is becoming very naughty. I have to teach him a lesson today. What does Mother Yashoda decide? The motor is also equally part of this entire mischief, because he was sitting on the motor and feeding the monkeys butter, right? So I will bind Krishna to this wooden motor. So Mother Yashoda decides that. So she gets the rope from the house. She tries Krishna she tries to tie Krishna to the wooden motor. But she finds that it is 2 fingers too short. Then she goes inside, gets all the ropes in the house, again comes and ties, and then again it's 2 fingers too short. And then Mother Yashoda is getting scared. Oh my God, so much of ropes I had brought additionally, and then Lala's waist is not increasing. How is it that I'm not able to bind Kana? And then she calls the gopis, oh Sakhis, get all the ropes from your house. We need to bind Krishna today. Go and get all the ropes. So the Sakhis go to their houses. All the ropes of Vrindavan have been brought to that place, right? And it is the auspicious day of Deepavali, right? Everyone wants to make sweets and so much of work is there. But everybody is focusing and concentrating on this Lila, because Krishna has become very naughty and today Krishna has to be taught a lesson. Okay, so all the gopis get all the ropes from the entire Vrindavan ropes is there. And Mother Yashoda is again trying. Again, it is 2 fingers too short. Mother Yashoda is exhausted. She does not understand what to do, but she is determined. She's endeavoring to the best of her ability to bind Krishna. Again and again she's trying. She's trying to get the ropes. Again and again she's trying. Seeing this, Krishna allows himself to be bound, not by the ropes, but by the ropes of love of Mother Yashoda. So the Acharyas explain that the 2 fingers too short, what is there? The first finger represents our endeavor to perform devotional service, our endeavor to bind Krishna in our hearts, to catch Krishna, right? There is this wonderful bhajan, right? Karagraha, that means in the prison house of my heart, I want to actually catch Krishna and hold him eternally. So when a devotee endeavors in this manner to catch Krishna and always bind him in his heart, and Krishna sees the sincerity of the devotee, what does Krishna do? Like how he saw the sincerity of Mother Yashoda.
the endeavor, the determination of Mother Yashoda, he allowed himself to be bound by the ropes of love of Mother Yashoda. Right? Rupa Goswami says in Bhakti Rasamrta Sindhu, Utsahat Nischaya Dhairyat Tattat Karma Pravartanat Sangatyaga Suto Vritte Sadbhid Bhaktit Prasiddhyati. Utsahat Nischaya Dhairyat Tattat Karma Pravartanat. Utsahat is also necessary. What is Utsahat? Enthusiasm. Nischayat, determination. And then Dhairyat. Dhairyat represents patience. That means while we execute our devotional service with enthusiasm and determination, we should have the patience to wait for Lord Krishna's mercy. So in this way, we understand that Lord Krishna actually allowed Mother Yashoda to bind him. Right? And then it is said that when Krishna appears, right? Yada yada hi dharmasya glanir bhavati bharata. Abhyuthanam adharmasya tadatmanam smrajamyaham paritranaya sadhunam vinashaya chadushkritam dharma samstapanarthaya sambhavami yuge yuge. So Krishna appears to establish the principles of religion, to protect the pious, to annihilate the miscreants. Right? It is said that Krishna appears for all these reasons. But the actual purpose of Krishna's descent in this material world is to give pleasure to his pure devotees. Right? Why Krishna appeared? To enjoy pastimes with Mother Yashoda. All these wonderful pastimes with Mother Yashoda. Right? The wonderful pastimes with the Gopas. Right? Going to graze the cows in the fields. Right? And all of this. And having lovely pastimes with the gopis. So that is the primary reason. And by the way, what happens? Krishna also kills the demons. He delivers the demons. He liberates the demons. Isn't it? Similarly, here we also have the Nala Kuvera and Manigriva, who were actually the sons of Kuvera, who were actually enjoying, right, in the Mandakini Ganga. When Narada Muni came, they were still so intoxicated and they were naked and they were enjoying in that Mandakini Ganga. And when Narada Muni came also, they did not cover themselves. So Narada Muni cursed them that since you are naked and you don't want to dress yourself, I am cursing you to become trees. Right? And Nalakuvera and Manigriva actually fall down at the lotus feet of Narada Muni and beg forgiveness. Right? They're the sons of Kuvera. Right? They beg forgiveness. And Narada Muni tells them that you will become trees in the courtyard of Nanda Maharaj. Right? And then Krishna will personally come and deliver you. Right? So from here, what we understand, lesson learned from here is even the curse of a pure devotee of the Lord is ultimately a blessing. Right? This looks apparently like a curse. Why Narada Muni actually cursed them to become trees, right? But but it's actually a blessing because they could get the personal darshan of Lord Sri Krishna. And in this way, when there's Nalakuvera and Manigriva were trees there in the courtyard, Krishna, in addition to giving this pleasure to Mother Yashoda, also, by the way, also performed this pastime. But he slowly moved along with the motor, to which he is tied. He moved slowly, right? And then he shook the two trees. And the two trees fell with a thud, dham, right? And then these two beautiful personalities, Nalakuvera and Manigriva, come up. They offer beautiful prayers to Lord Sri Krishna. And in this way, they get delivered and then they go back to the heavenly planets like that. So this is the beautiful pastime of Lord Damodara. So why is he called Damodara? Dama means rope. Udara means belly. Right? So Mother Yashoda actually bound with the ropes of love, right? You cannot bind Krishna with ordinary ropes, right? So it's Mother Yashoda is actually binding Lord Krishna's belly, right? Udara with Dhama, which is the ropes. So that is why Krishna is called Dama Udara. That means Damodara. He who is bound in his belly by the rope of Mother Yashoda's love, right? Various pastimes, Krishna has different names. Rishikesha, Madhava, Sridhara, Padmanabha, like that. Krishna has got another name after this Lila, which is Damodara, right? And some of the acharyas also explain that without the mercy of Srimati Radharani, who is the mother of devotion, one cannot bind Krishna. It is said, some of the acharyas say that Srimati Radharani was also present there in this Lila. And when the Mother Yashoda was actually getting the ropes from everywhere, Srimati Radharani pulled out her ribbon and she gave Mother Yashoda. And this ribbon, right, when Mother Yashoda used this ribbon, she was able to bind Krishna. So that is why it is said, it is only by the mercy of Srimati Radharani that one can actually bind Krishna. The unconquerable Krishna gets conquered by the devotees' devotion when Srimati Radharani recommends such a devotee to Lord Krishna. Right? When our own file, when Krishna sees our file, what happens? Krishna will throw, at least my file, Krishna will throw it in the dustbin. Useless. Many lifetimes, no use.
right? But when Srimati Radharani sees our sincere endeavor, right, she will not allow Krishna to open the file, right? Krishna will pass the file. When Radharani recommends us, Krishna will pass the file without even looking at it. And that is our only hope. That is why in the last verse they sing, Namo Radhikayai Tvadiya Priyayai Namo Ananta Leelaya Devaya Tubhyam. Right? Namo Radhikayai Tvadiya Priyayai. This Leela is primarily Yashoda Maya and Krishna. But why has Satyavrata Muni, who's written this song, mentioned about Srimati Radharani? It is only with the mercy of Srimati Radharani that we can please Krishna, that we can perform devotional service to Lord Shri Krishna, that we can bind Krishna and hold Krishna in our hearts forever. Shri Shri Radha Damodar Bhagavan ki jai, Jagat Guru Srila Prabhupada ki jai, Shri Shri Yashoda Damodar ji ki jai, Anant Koji Gaura Bhakta Vrind ki jai, Jai Gaura Premanande, Hari Hari Bol, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Okay, so now we will sing the Damodar Ashtakam, and I will also, and the end, when we are chanting the Hare Krishna Mahamantra, after the Damodar Ashtakam, then I will spotlight my deities here, Yashoda Damodar. Then we can all offer deep dan to Yashoda Damodar. Okay, so we'll start with Damodar Ashtakam for the pleasure of Shri Shri Radha Damodar, for the pleasure of Yashoda Damodar. Hare Krishna. Namamishwaram Shachitanandarupam Tasat Kundalam Gokule Brajamanam Yashodhabhiyolukaladhavamanam Paramrishtamatyantato Drutya Gopya Rudantamohurnetra Yugmam Rijantam Karamboja Yugmena Satanka Netram Mohoshvasagam Patri Rekhanka Stita Graivam Damodaram Bhaktivadam Iti Drikshvalila Virananda Kunde Swagosham Nimajantamakyapayantam Tadiyeshitagneshu bhaktairjitatvam Punah prematastam satavruti vande Varam deva moksham na mokshavadim va Nachanyam vrineham vareshadapiha Idam teva purnata gopala balam Sada me manasya virashtam kimanye Idam te mukambojam atyanta nilaye Vritam kuntalai snigdha rakyaischa gopyam Mohoschambitam bimbarakadaram me Manasya virashtam malam lakshalabhaye Namo Deva Damodarananta Vishnu Prasida Prabho Dukha Jalabdi Magnam Kripa Drishti Vrishtyati Dinam Badano Grihane Shamamagyam Yedyakshi Drishya Kuveratmajau Bhadda Murtyaiva Yadvat Tvayamochitau bhakti bhajau kritau cha Tata prema bhaktim swakame prayacha Namo kshegraho me sthidamodareha Namaste stu dhamne suradipti dhamne Tvadiyodarayata vishwasya dhamne Namo Radhikayai Tvadiya Priyayai Namo Ananta Leelaya Devaya Tubhyam Namo Radhikayai Tvadiya Priyayai Namo Ananta Leelaya Devaya Tubhyam Hare Krishna Krishna Krishna
Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Jaya Radha Damodar, Radha Damodar, Radha Damodar, Radhe Radhe. Jaya Yashoda Damodar, Yashoda Damodar, Yashoda Damodar, Damodara. Jaya Jaya Prabhupada, Prabhupada, Prabhupada. Jaya Jaya Prabhupada. Jaya Jaya Gurudev, Jaya Gurudev, Jaya Gurudev, Jaya Srila Gurudev Nittai Gaura Hari Bol, Hari Bol, Hari Bol, Hari Bol. Shri Shri Radha Damodar Bhagavan ki jai, Jagat Guru Srila Prabhupada ki jai, Srila Gurudev ki jai, Ananta Koti Gaura Bhakta Vrinda ki jai, Nitai Gaura Premanande, Hari Hari Bol. Hare Krishna. Now we'll start with Srimad Bhagavatam prayers. First we'll start with Gajendra's prayers. Gajendra, we remember that Gajendra was actually King Indradyumna in his previous life. However, having committed an offense, he got a body of an elephant, right? However, even in the body of the elephant, he had not done any devotional service in the body of the elephant. He had actually come to enjoy along with his relatives. He put his foot in the ocean, and this crocodile actually caught hold of his foot. Right at that time, Gajendra, by the mercy of Lord Vishnu, by the mercy of Lord Krishna, could remember all of the prayers that he recited in his previous life. That is the potency of prayers to the Supreme Personality of Godhead, right? Swalpam api yasya dharmasya trayate mahato bayat. Krishna says in Bhagavad Gita, Swalpam api yasya dharmasya. Even a little bit of devotional service. Shravanam, Kirtanam, Smaranam, Archanam, Mandanam, Dasanam, Dasyam, Sakyam, Atmanivedanam. Whatever devotional service we do, even a little bit of devotional service can actually protect us from the greatest type of fear. This Gajendra Moksha prayers, right, is a very good example, is very, very hope-giving that whatever be the state, Krishna will give us the remembrance, right? Sarvasya chaham hridi sannivishto matha smritir jnanam apohanam cha. Matha smritir jnanam apohanam. Krishna only gives smriti, remembrance, jnanam, knowledge, and apohanam, forgetfulness, right? Gajendra was in complete forgetfulness because he's in the body of an elephant. However, when he was actually caught by the crocodile, when he was in distress, he immediately remembered the prayers that he had recited in his previous life as King Indradyumna. In this way, Krishna gave him remembrance. So that is the power of prayers. So we'll chant these prayers, praying for the mercy of Lord Krishna, that may we always remember Krishna and may we never forget him. So, what is that verse? Smartavya satatam Vishnur vismartavyo na jatuchit sarve vidhi nishedhyasur etayoreva kinkarah. Smartavya satatam Vishnur, always remembering Krishna. Vismartavyo na jatuchit, never forgetting Krishna. Sarve vidhi nishedhyasur, all the rules and regulations that we follow. Getting up in the morning, performing Mangala Arati, performing Darshana Arati, performing Guru Puja, performing Bhoga Arati, performing Gaura Arati, performing Shaina Arati, chanting our 16 rounds, following the regulative principles. All the rules and regulations, Yama and Niyama, are only for these two purposes. Always remembering Krishna, never forgetting Krishna. Etayor eva kinkaraha. These two, everything, all the rules and regulations are servants of these two principles. What are those two principles? Smartavya satatam Vishnur vismartavyo na jatuchit. Always remember Krishna, never forget Krishna. So praying this and this mood of complete surrender to Lord Krishna,
We will recite these prayers. Shri Gajendra Uvacha Om Namo Bhagavate Tasmai Yata Etachidatmakam Purushaya Dibijaya Pareshaya Abhidimahi Yasmin idam yataschedam yenedam ya idam swayam yosmat parasmat cha paras tam prapadye swayam bhuvam Yasvatmanidam nijamaya kvachit vibhatam kvachatat tirohitam avidyadrikshaksh ubayam tadikshate sa atmamulo vatumam parat paraha kalena panchattvamideshu kritsnasho lokeshu paleshu chu sarvahetushu tamastadasit gahanam gabhiram yastasya pare vivirajite vibhuhu nayasya deva rishayap padam vidur Jantu punakkorti gantumiritum Yatanatasya kritibir vichishtato Duratyayanukramana samavatu Didrikshavo yasya padam sumangalam Vimukta sangamunaya susadavah Charantya loka vritamavranam vane Putatma bhuta suhrada samekatihi Na vidyate yasya cha janma karma va Na nama rupe gunadosha eva va तथापि लोकाप्यय संभवायया स्वमायया तान्यनुकूलमृच्छति तस्मै नमः परेशय ब्रह्मणे अनन्तशक्तये अरूपयोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदूराय मनसश्चेतसामपि सत्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाण सुख संविदे नमः शान्ताय घोराय मूढाय गुणधर्मिने निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रिय गुणद्रष्ट्रे सर्व प्रत्यय हेतवे असताचाय योक्ताय सदा भासाय ते नमः नमो नमस्ते अखिल कारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो अपवर्गाय परायणाय गुणारणीचन्न चिदुष्मपाय तक्षोभ विस्फूर्जितमानसाय नैष्कर्म्य भावेन विवर्जितागमा स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीता प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजप्त ग्रहवित्त जनेषु शक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभि स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थ विमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किं चाशिशोरात्यभिदेहमव्ययं करोतु मेधभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्ना अति अद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्द समुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवाति दूरम् अनन्तमाद्यं परिपूर्णमीदे यस्य ब्रह्मादयो देवा वेदलोकाश्चराचराः नामरूप विभेदेन फल्गव्यचकलया कृताः यथार्चिषोऽग्ने सवितुर्गवस्तयो निर्यान्ति संयान्ति असकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनःखानि शरीरसर्गाः स वै न देवासुरमर्त्यतीर्यन् न स्त्री न सन्दो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेणाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वम् अविश्वं विश्ववेदसं विश्वात्मानम् अजं ब्रह्म
प्रणतोऽस्मि परं पदं योगरन्दितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्य वेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्चक्त्यायं धियाहतं तं दुरत्यया महात्म्यं भगवन्तम् इतोऽस्म्यहम् हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे Hare Krishna. So now we'll recite the Gopi Geetam. Yeah. Okay. So I just wanted to share one pastime. Shri Radha Govinda Maharaj, I believe, said this. I heard it in Amarendra Prabhu's class that His Holiness Radha Govinda Swami Maharaj said, when somebody asked Maharaj that we don't have time to recite so many prayers, Maharaj. So what is that one prayer? If we recite, then it is amounting to telling all the prayers. So in this way, when somebody asked Shri Radha Govinda Maharaj, Maharaj told that if you simply chant the Gajendra Moksha prayers, right, then you will be able to, it is amounting to actually recite all the prayers, right? That is the most important, that is the importance that Shri Radha Govinda Maharaj assigned to Gajendra Moksha prayers, right? If you simply chant this Gajendra Moksha prayers, it is amounting to chanting all of the prayers. Hare Krishna. So now we will, okay, now I will open this Shri Gopi's prayers. Just give me 1 second. Yeah. So this is Gopi Geetam from Canto 10, Chapter 31, verses 1 to 19 of Srimad Bhagavatam. So these prayers are very exalted, but in this most auspicious month of Damodar, since it's the month of Srimati Radharani, so we are taking, we'll just only recite the verses from Gopi Geetam, because this was very, very dear to Lord Chaitanya Mahaprabhu, right? When Pratap Rudra, the king, wanted to meet Chaitanya Mahaprabhu said, I cannot meet with the king. However, by the association, it's only with the mercy of devotees that we can actually get Krishna Prema. We can get the love of Krishna, right? So the associates of Chaitanya Mahaprabhu, Swarup Damodar Prabhu, Ramananda Rai, all of them actually asked King Pratap Rudra, because King Pratap Rudra was a king, right? Chaitanya Mahaprabhu said a sannyasi should not meet with a Vishayi. Vishayi means a materialist, right? Because of that, Chaitanya Mahaprabhu was not willing to meet Pratap Rudra. But Swarup Damodar and the other associates of Chaitanya Mahaprabhu were so merciful, knowing the sincerity of King Pratap Rudra, they asked Pratap Rudra to dress himself as a mendicant, as a Brahmana, and join the Rath Yatra. Right, and then what happened when Chaitanya Mahaprabhu was actually taking rest after the Rath Yatra in the garden, that time Pratap Rudra went disguised and he was massaging Lord Chaitanya's lotus feet. And while he was doing so, he was reciting this Gopi Geetam. And in this way, he pleased Chaitanya Mahaprabhu simply by reciting this Gopi Geetam. So we will try to sing this Gopi Geetam prayers in the mode of the servant of the servant of the servant. Right, that is our actual position. Jivera Swarupa Hoye Krishnera Nitya Das. Only when we recite these prayers in the mode of the servant of the servant of the servant of the divine couple, only then these prayers will have effect. Otherwise, these prayers themselves will automatically give the opposite effect. That is why it is very, very important to have the right mood when we are reciting Gopi Geetam, especially these prayers, right? So I'll share my screen. Gopya uchuhu jayati te dikam janmana braja shrayata indira shashvadatrahi
दयितदृश्यतां दिक्षुतावकाश त्वयि धृताशवस्त्वां विचिन्वते शरदुदाशये साधुजातसत् सरसिजोधरा श्रीमुषादृशा सुरथनाथ ते शुल्कदासिका वरदनिघ्नतो नेह किं वद ईशजलाप्ययात् व्यालराक्षसात् वर्षमारुतात् वैद्युतानलात् वृषमयात्मजात् विश्वतो भयात् ऋषभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवान् अखिल देहिनाम् अन्तरात्मदृक् विघ्नसार्थितो विश्वगुप्तये सखौ देहिवान् सात्वतां कुले विरचिता भयं वृष्णिदूर्यते चरणमीयुषां संश्रुतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकरग्रहम् व्रजजनार्तिहन् वीरयोषितां निजजनस्मया ध्वंसनस्मिता भज सखे भवात् किङ्करीस्मनो जलरुहाननं चारुदर्शया प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकृचेषु न कृन्दिहृच्छयं मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षणा विधिकरीरिमा वीरमुह्यति रधरसीधुना प्याययस्वना तव कथामृतं ताप्तजीवनं कविविरीदितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ये पूरिराजना प्रहसितं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलम् रहसि संविदो या हृदि स्पृशा कुहकनो मना शोभयन्ति चलसि यद्वृजात् चारयन् पशून् नलिनसुन्दरं नातते पदं शिलतृणाङ्कुरै सीदतीति न कलिलता मना कान्त गच्छति दिनपरीक्षये नीलकुण्टलैर्वनरुहाननं बिभ्रदावृतं गणरजस्वलं दर्शयन् मुहुर्मनसि न स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणनस्तनेषु अर्पयादिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागवे स्मारणं नृणां पितरवीरनस्ते अधरामृतम्
अतति यद् भवान् अहनिकाननं त्रुतियुगायते त्वामपश्यताम् कुटिलकुण्टलं श्रीमुखं च ते जडौ दीक्षताम् पक्ष्मकृदृशाम् अतिसुतान्वया भ्रातृबान्धवान् अतिविलङ्घ्यते अन्त्यच्युतागता गतिविदस्तवोद् गीतमोहिता चितवयोषिता कस्त्यजेन्निशि रहसि संविदं हृच्चयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदुराश्रियो वीक्षणामते मूरति स्पृहा मूयते मना व्रजवनौकसां व्यक्तिरङ्गते वृजिनहन्त्र्यलं विश्वमङ्गलम् त्यजमनाक्षणास्त्वत्स्पृहात्मनां स्वजनहृद्रुजां यन्निषूदनम् यत्ते सुजातचरणाम्बुरुहं स्तनेषु बीताशनै प्रियदधीमहि कर्कशेषु तेनातवीमतसि यद्व्यततेन किं स्वेत् पूर्वादिभिर्भ्रमतिभिर्भवदायुषं नः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा. So now we'll we chanted the Hare Krishna Maha Mantra. If there is any mistakes in the pronunciation, any incorrect mood also that might have just crept up when we are chanting this Gopi Gita, we beg for forgiveness. Right? When we chant the Hare Krishna Maha Mantra, when we sincerely beg for any offenses, beg for forgiveness for any offenses committed knowingly or unknowingly, then the holy name of the Lord is all forgiving. Right? Hare Krishna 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 Hare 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 Rama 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 Hare Hare. So we are not committing sinful acts on the strength of the holy name, but we want to sincerely recite these prayers for the pleasure of Guru and Gauranga. But in the course of doing this, in case there are any offenses, any mistakes in the recitation or the pronunciation, then we request their lordships to kindly forgive us. Right? That was the intention. Hare Krishna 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 Hare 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 Rama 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 Hare Hare. So we know that Lord Chaitanya Mahaprabhu is non-different from Lord Sri Krishna. Chaitanya Mahaprabhu is Lord Krishna who appeared in the mode of Srimati Radharani. Since this is the month of Srimati Radharani, we thought we'll just recite the Chaitanya Charitamrita Mangalacharan prayers. This has been written by Srila Krishnadas Kaviraj Goswami Maharaj, which actually shows the position of Panchatattva Sri Chaitanya Mahaprabhu. So for our own purification and for the pleasure of all the devotees, we'll recite the Mangalacharan prayers from Chaitanya Charitamrita Adi Lila. Mande Gurun Isha Bhakta Isham Ishavatarakam Tat Prakasham Satat Shakti Krishna Chaitanya Samyakam Vande Shri Krishna Chaitanya Nityanando Sahodito Gaurode Pushpavantau Chitrau Shandau Tamonudau Yadadvaitam Brahmopanishadi Tadapyasya Tanubha Ya Atma Antaryami Purusheti Sosham Sa Vibhavaha Shad Aishwaryai Purno Yaiha Bhagavan Swayam Mayam Na Chaitanya Krishatvam Paramiha Anarpita Charim Chirat Karunayavatirna Kalao Samarpayutumunnatojvalarasam Subhakti Shriyam Harihi Purata Sundara Juti Kadamba Sandipitaha Sada Hriday Kandare Suratuvaha Shachinandanaha Radha Krishna Pranaya Vikritir Ladini Shakti Rasmat Eka Atmana Abhibhuvi Puradeha Vedam Jatautau Chaitanyakyam Prakatamaduna Tadvayam Chaikyamaptam Radha Bhavajuti Suvalitam Naumi Krishna Swarupam Shri Radhaya Pranaya Mahima Hidrisho Vanayaiva
स्वाध्यो येनाद्भुतमधुरिमा कीदृशो वा मदीयः सौख्यं चास्यामत् अनुभवतः कीदृशं वेति लोभात् तद्भावद्यः समजनि शचिगर्भसिन्धौ हरिन्दुः सङ्कर्षणकारणतो यशायी गर्भोदशायी च पयोब्दिशायी शेषश्च यस्यां सकलास नित्या नन्दाख्य रामा शरणं ममास्तु मायातिथेव्यापि वैकुण्ठलोके पूर्णैश्वर्ये श्रीचतुर्व्यूह मध्ये रूपं यस्योद्भाति संकर्षणाख्यं तं श्रीनित्यानन्दरामं प्रपद्ये मायाभर्ता जण्ड संगाश्रयाङ्गा शेते साक्षात् कारणं बोधि मध्ये यस्यैकांशः श्रीपुमान् आदिदेवस् तं श्रीनित्यानन्दरामं प्रपद्ये यस्यां शंशः श्रीलगर्भोदशायी यनाभ्यब्जं लोकसङ्गातनालं लोकश्रष्टु सूतिका धाम धातुस् तं श्रीनित्यानन्दरामं प्रपद्ये यस्यां शंशमः परमात्मा किलानां पोष्टा विष्णुर्भातिरुग्धाब्दिशायी क्षौणी भर्ता यत्कलासोऽप्यनन्तस् तं श्रीनित्यानन्दरामं प्रपद्ये महाविष्णुर्जगत्कर्ता मायया यस्सृजत्यदः तस्यावतार एवायम् अद्वैताचार्य ईश्वरः अद्वैतं हरिनाद्वैतात् आचार्यं भक्तिसंशनात् भक्तावतारम् ईशं तम् अद्वैताचार्यमाश्रये पंचतत्वात्मकं कृष्णं भक्तरूपस्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्तशक्तिकं जयतां सुरदौ पंगोर् मम मन्दमतेर्गति मत्सर्वस्वपदाम्बोजौ श्रीराधा मदनमोहनौ दिव्याद्वृन्दारण्यकल्पद्रुमादः श्रीमद्रत्नागार सिंहासनस्थौ श्रीमद्राधा शीलगोविन्ददेवो प्रेष्ठालिपि सेव्यमानौ स्मरामि श्रीमान् रासरसारम्भीर् वंशीवद ततस्थितः कर्षन् वेणु स्वनैर्गोपीर् श्रीगोपीनाथा श्रीयेस्तुनः जय जय श्रीचैतन्य जय नित्यानन्द जय द्वैतचन्द्र जय भक्तवृन्द जय जय श्रीचैतन्य जय नित्यानन्द जय द्वैतचन्द्र जय गौरभक्तवृन्द जय जय श्रीचैतन्य जय नित्यानन्द जय द्वैतचन्द्र जय गौरभक्तवृन्द हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधार श्रीवासादि गौरभक्तवृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे Hare Krishna. So now we'll recite the Brahma Samhita prayers. These are the prayers of glorification of Lord Shri Krishna by Lord Brahma. We all belong to the Brahma Madhva Gaudiya Vaishnava Sampradaya. So our Adi Guru is Lord Brahma. Right? Tene Brahma Hriday Adi Kaviye Muyanti Yat Suraya. In Srimad Bhagavatam, Lord Vedavyasji actually says Tene Brahma Hriday Adi Kaviye Muyanti Yat Suraya. Right? Tene Brahma Hridaya, that is in the heart of Brahma, Lord Krishna actually revealed the transcendental knowledge. And when Brahma was created from the navel of Garbhodakashaya Vishnu, when the lotus stem stemmed out of the navel of Garbhodakashaya Vishnu, Brahma was seen on the lotus. Right? Brahma did not know what to do. Right? Brahma is not the original creator. Krishna is the original creator. And Bhagavatam talks about Sarga and Visarga. Sarga is the original creation by Krishna, while Visarga is actually the secondary creation that is done by Brahma. So when Brahma was created, he did not know what he was supposed to do. So he was actually thinking what to do. He went up and down the lotus stem to find out, but it was total darkness. That time, Krishna revealed in his heart, Tene Brahma Hridaya Adi Kavi. What did he reveal in his heart? He revealed in his heart the tapa, like that he heard the sound. And when he did the tapasya for thousands of years, that time Lord Krishna actually revealed this transcendental knowledge, which is called the Chatur Shloki Bhagavatam. The 4 verses of Bhagavatam. It was revealed in the heart of Brahma. Right? So that is why Brahma is the first person who received this transcendental knowledge from Lord Shri Krishna. So we will recite the prayers of what Brahma, how he glorifies the Supreme Personality of Godhead. He's called Govinda. We saw how
Krishna is called Dama Udara. Why is he called Dama Udara? Damodara, because he was bound in his belly by the ropes of love of Mother Yashoda. Now here we see Krishna is addressed as Govindam Adi Purusham Tamaham Bhajami. And every paragraph ends with Govinda. Why is Krishna called Govinda? Go means cows and go also means senses. Right? One who gives protection to the cows, right? And one who gives pleasure to the senses, those senses which are engaged in the service of the Lord, they get pleasure. That pleasure is provided by Govinda, one who gives pleasure to the cows and the senses. So we'll recite the Brahma Samhita prayers. Ishwaraha Parama Krishna Sachidananda Vigraha Anadiradi Govindaha Sarva Karana Karanam Chintamani Pragrasadmasukalpa Vriksha Lakshavruteshu Surabhira Vipalayantam Lakshmi Sahasrashatasam Brahma Sevyamanam Govindamadi Purusham Tamaham Bhajami Venum Kwanantamaravinda Dalayakaksham Barhavatam Samasitam Buddha Sundarangam Kandarpakoti Kamaniya Visesha Sobham Govindamadi Purusham Tamaham Bhajami Alola Chandrakala Sadvanamalya Vamshi Ratnangadam Pranekeli Kalavilasam Shamam Tribangalalitam Neta Prakasham Govindamadi Purusham Tamaham Bhajami Angani Yasya Sakalendriya Vrittimanti Pashyanti Panti Kalayanti Chiram Jaganti Ananda Chinmaya Sudujwala Vigrahasya Govindamadi Purusham Tamaham Bhajami Advaitam Achyutamanadi Manantarupam Adyam Purana Purusham Navayauvanam Cha Vedeshu Durlamam Atma Bhakto Govindamadi Purusham Tamaham Bhajami Pantastu Koti Shatavat Sarasam Pragamyo Vayuratapi Manaso Muni Pungavanam Sopyasti Yat Prapadasimnya Vichintya Tatve Govindamadi Purusham Tamaham Bhajami Ekopya Saurachayitum Jagadanda Kotim Yachaktirasti Jadadanda Chayayadanta Andantarasta Paramanu Chayantarastam Govindamadi Purusham Tamaham Bhajami Yadbhava Bhavitadiyo Manujastataiva Samprapya Rupa Mahima Sanayana Bhushaha Shukteryameva Nigama Pratitaistuvanti Govindamadi Purusham Tamaham Bhajami Ananda Chinmaya Rasa Pratibhavitabhis Tavirya Eva Nijarupataya Kalabhihi Goloka Eva Nivasati Akilatma Bhuto Govindamadi Purusham Tamaham Bhajami Premanjana Churita Bhakti Vilochanena Santa Sadaiva Hridayeshu Vilokayanti Yam Shama Sundaram Achintya Gunaswarupam Govindamadi Purusham Tamaham Bhajami Ramadi Murti Shukalani Amena Tishtan Nana Avataram Akarod Bhuvaneshu Kintu Krishna Swayam Samabhavat Paramapumanyo Govindamadi Purusham Tamaham Bhajami Yasya Prabha Prabhavato Jagadanda Koti Koti Shashesha Vasudadi Vibhuti Binnam Tad Brahma Nishkalam Anantamashesha Bhutam Govindamadi Purusham Tamaham Bhajami Maya hi yasya Jagadanda Shatanni Sute Traigunya Tad Vishaya Veda Vitayamana Sattvaavalambi Parasattva Vishuddha Sattvam Govindamadi Purusham Tamaham Bhajami Ananda Chinmaya Rasatmataya Manasu Yapraneenam Pratifalam Smaratam Upetya Lila Yidena Bhuvanani Jayatya Jasram Govindamadi Purusham Tamaham Bhajami Golokanami Nijadamni Chale Jatasya Devi Mahesha Haridam Shuteshu Teshu Tete Prabhavani Chaya Vidaschayena Govindamadi Purusham Tamaham Bhajami Shrishti Sthiti Pralaya Shadana Shakti Reka Chayeva Yasya Bhuvanani Vibharti Durga Ichchanurupamapi Yasya Chatirsa Tesha Govindamadi Purusham Tamaham Bhajami Kshiram Yatadadi Vikara Vishesha Yogat Sanjayate Nahi Tata Pradagasti Hetuho Yashambudam Apitata Samupaiti Karyat Govindamadi Purusham Tamaham Bhajami Deeparchireva Hitashantaram Abhyupetya Deepayate Vivrita Hetu Samana Dharma Yastadrige Vihicha Vishnutaya Vibhati Govindamadi Purusham Tamaham Bhajami Yakaranarnavajale Bhajati Smayoga Nidram Ananta Jagadanda Swaroma Kupaha Adhara Shaktim Avalambya Param Swamurtim Govindamadi Purusham Tamaham Bhajami Yasyekya Nishvasita Kalam Matavalambya Jivanti Roma Vilaja Jagadandanatha Vishnur Mahan Sayha Yasya Kala Vishesho Govindamadi Purusham Tamaham Bhajami
भस्मन्यतश्मशकलेषु निजेषु तेजः स्वीयं कियत् प्रकटयति अपि तद्वदत्र ब्रह्मा ये स जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिराय कुम्भ द्वन्द्वे प्रणामसमये स गणाधिराजः विघ्नं विहन्तुमलवस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मही गगनमम्बुमरुदिशश्च कलस्ततत्म मनसीति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेष सविता सकलाग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजः यस्यज्ञया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोतपापनिचय श्रुतयस्तपंशी ब्रह्मादिगीतपदगवदयश्च जीवः यद्दत्तमत्र विभव प्रकटप्रभाव गोविन्दमादिपुरुषं तमहं भजामि यस्त्विन्द्रगोपमतवेन्द्रमहोस्वकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दाहति किन्तु च भक्तिभाजं गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजा प्रणयादिभीति मोहगुरुगौरवसेव्यभावैः सञ्चिन्त्य तस्य सदृशं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रिया कान्ता कान्ता परमपुरुषा कल्पतरवो द्रुमा भूमिश्चिन्तामणि गणमयीतोऽयम् अमृतं कथा गानं नाट्यं गमनम् अपि वंसि प्रियसखी चिरानन्दं ज्योति परमपि तत् अस्वध्यम् अपि च स यत्र क्षीराब्धि श्रवति सुरभीभ्यश्च सुमहान् निमेषर्धक्योपव्रजति न हि यत्रापि समयः भजे श्वेतद्वीपं तमहं ह्य गोलोकमिति यं विदन्तस्ते सन्तक्षिति विरलचराकटिपये ईश्वर परम कृष्ण सच्चिदानन्दविग्रह अनाधिरादिर्गोविन्दः सर्वकारणकारणं जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधार श्रीवासादि गौर भक्तवृंदा हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा. So now we'll recite. Now we are going to the last section of chanting the Gita Mahatmya prayers, and then we will chant the 700 verses of Bhagavad Gita, and then we will end with Harinam Sankirtan. Okay. Yeah. So I hope all of you will be able to see the screen of Gita Mahatmya. Yeah. Okay. Yeah. Okay. Hare Krishna. Gita Mahatmya. This was written by Shripad Adi Shankaracharya. Yeah. Gita Shastram idam punyam yappatet preta puman Vishnu padam avapnoti bhaya shokadi varjitah Gita dhyayana shilasya pranayama parasya cha naiva santi hi papani purva janma kritani cha maline mochanam pumsam jalasnanam dine dine sakrit Gita mrita snanam samsara malanashanam Gita sugita kartavya kim anyai shastra vistaraihi Yasvayam Padmanabhasya Mukha Padmadvini Shrita. See here again, the name of Vishnu is given as Padmanabhasya, one whose navel is like lotus. Padma means lotus, Nabhasya means navel. So like this, Krishna, Lord Vishnu has many names according to the guna and the various pastimes that he performs. Lila, right? Bharat Amrita Sarvasam Vishnur Vaktradvini Shritam Gita Gangotakam Pitva Punarjanma na Vidyate Sarvopanishado Gavo Dugda Gopala Nandanaha Partho Vatsaha Sudhir Bhokta Dugdam Gita Amritam Mahat Ekam Shastram Devaki Putra Gitam Eko Devo Devaki Putra Eva Eko Mantrastasya Namani Yani Karma Pyekam Tasya Devasya Seva Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare,
Hare Rama, Rama Rama, Hare Hare. I will read Bhagavad Gita as it is, 700 verses. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Dhritarashtra Uvacha Dharmakshetre Kurukshetre Samavetayuyutsavah Mamaka Pandavaschaiva Kima Kurvata Sanjaya. Sanjaya Uvacha Drishtva tu Pandavanikam Vyudam Duryodhanasthatha Acharyam Upasamgamya Raja Vachanam Abravit Pashaitam Panduputranam Acharyam Hitamam Sumum Vyudham Drupadaputrena Tavasishyena Dhimata Atrasura Maheshwasa Bhimarjuna Samayudi युयुधानो विरातश्च द्रुपदश्च महारथः दृष्टकेतुश्चैकितान काशीराजश्च वीर्यवान् पुरोजित् कुन्तिभोजश्च सैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमोजश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तन्निबोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थाम विकर्णश्च सौमादत्तेस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशास्त्रपरहरणा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माविरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीमाविरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धपितामहः सिंहनादं विनद्योचै शङ्खं दद्मो प्रतापवान् ततः शङ्खश्च वीर्यश्च पाणवानकगोमुख सहशैवाभ्यहन्यन्त स शब्दस्तु मिलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यो शङ्खो प्रदत्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौन्द्रं दद्मो महाशङ्खं भीमकर्म वृकोदरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोष मणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विरातश्च सात्यकीश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खं दद्मु पृथक् पृथक् सघोषदार्तराष्ट्राणां हृदयानि विदारयत् नभश्च पृथिवीं चैव त्युमिलोऽभ्यनुनादयन् अदव्यवस्थितान् दृष्ट्वा दार्तराष्ट्रान् कपीध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदम् आह महीपते सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युता यावत् एतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् अवेक्ष्येऽहं य एतेऽत्र समागताः दार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रिये चिकीर्षवः संजय उवाच एवं युक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षितम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यत्स्तान् पार्थ पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रन् पौत्रन् सखीं सदा स्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन् इदमब्रवीत् अर्जुनोवाच दृष्ट्वेमां स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च सुशरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंशते हस्तात् त्वक्चैव परिधह्यते न च शक्नोमि अवस्थातुं ब्रह्मतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगसुखानि च त इमेव स्थिता युद्धे प्रणं त्यक्त्वा धनानि च आचार्य पितरा पुत्रास्तथैव च पितामहाः मातुलाः श्वशुरा पौत्रा शला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किं नु मही कृते निहत्य दार्तराष्ट्रान् को का प्रीति स्या जनार्दन पापमेवाश्रयेदस्मन् हत्वैतान् आततायिनः तस्मान्नाह वयं हन्तुं दार्तराष्ट्रान् सबन्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यदि अपि एतन् पश्यन्ति लोभोपहत चेतसः कुलक्षया कृतं दोषं मित्रद्रोहे च पातकं
कथं न ज्ञेयम् अस्माभिः पापादस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्याद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मो विभवत्युत अधर्माव्यवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो हि येषं लुप्तपिण्डोदकक्रियाः दोषेरेते कुलज्ञानं वर्णशङ्करकारकैः उत्स्याद्यन्ते जातिधर्मा कुलधर्मश्च शाश्वतः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीति अनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्ररणे हन्योस्तन्मे क्षेमतरं भवेत् संजय उवाच एवं उक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य शरं चापं शोक संविघ्नमानसः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. Chapter 2, contents of the Gita summarized. Sanjay Uvacha tam tata kripayavishtam ashurupurnakulekshanam ishidantam idam vakyam uvacha madhusudanah Shri Bhagavan Uvacha putastvakasmalamidam vishame samupasthitam anaryajustam asvargyam akirtikaram arjuna klaibyamma smagama partha naitatvai upapadyate shudram hridaya daurbalyam tvaktotishtha parantapa अर्जुन उवाच कथं भीष्मम् अहं संख्ये द्रोणं च मधुसूदन ईशुभिः प्रतियोत्स्यामि पूजर्हा परिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भुक्तुं भैक्ष्यमपि ह लोके हत्वार्थकामांस्तु गुरूनिहैव पुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मा कतरन्नागरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्वानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नं न हि प्रपश्यामि ममापमनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नवृद्धं राज्यं सुराणामपि चाधिपत्यम्. संजय उवाच एवं युक्त्वा ऋषिकेशं गुडाकेश परन्तप न योच्य इति गोविन्दं युक्त्वा तूक्ष्णीं बभूवः तमुवाच ऋषिकेश प्रहसन् इव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः श्रीभगवान् उवाच अशोचानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गताशुन् अगतासुंश्च नानुशोचन्ति पण्डितः न त्वैवाहं जातुनाशं न त्वं नेमे जनाधिपाः न चैव न भविष्याम सर्वे वयम् अतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तर प्राप्तिर्धीरस्तत्र न मुह्यति मात्रस्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदः अगमापायिनो अनित्यास्तां प्रतीक्षस्व भारत यं हीनाव्यटन्त्यन्ते ते पुरुषं पुरुषर्षव समदुःखसुखं धीरं सोमृत्यात्वाय कल्पते नाशतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यशोक्तशरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषः पार्थ कं घाटयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अचेद्योऽयम् अदायोऽयम् अक्लेद्यो शोषेव च नित्यसर्वगतस्थाणोरचलोऽयं सनातनः
अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मात् एवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मम् अपि चावीक्ष्य न विकम्पितुमर्हसि धर्म्याद्युद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अत चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कतिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिर्मरणात् अतिरीच्यते पयाद्रणात् उपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यस्यासि लाघवम् अवाच्यवादं च बहून् वदिष्यन्ति तवाहितः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि ईशा ते भीता सांख्ये बुद्धिर्योगे त्विमं शृणु बुद्ध्या युक्तो यया पार्थ कर्म बन्धं प्रहस्यसि नेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पम् अपि अस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकः कुरु नन्दन बहुशाखा ह्यनन्तश्च बुद्धयो व्यवसायिनां यामिमं पुष्पितं वाचं प्रवदन्ति अविपश्चितः वेदवादरता पार्थ न अन्यदस्तिवादिनः कामात्मान स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तया अभर्तचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्या विषया वेदा निस्त्रैगुण्यो भव अर्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदापाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भुर्मा ते संगोऽस्त्व कर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण हि अवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्य कृपणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगो कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुनोवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभासेत किम् आसीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मनः तुष्ट स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहः वीतरागभयाक्रोधः स्थिताधीर्मुनिरुच्यते यः सर्वत्रानभिष्णेहस्तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञप्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञप्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसावर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो हि अपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वाशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसान् संगस्तेषुपजायते संगात् संजायते कामः कामत् क्रोधोद्विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेष विमुक्तैस्तु विषयान् इन्द्रियैश्चरन् आत्मवश्येर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते
नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत शान्तिर् अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञं वायुर्नावम् इवाम्बसि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञप्रतिष्ठिता या निशा सर्वभूतानां तस्मिन् जागृति संयमी तस्यां जागृति भूतानि सा निशा पश्यतो मुनेः अपूर्यमानम् अचल प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वे शान्तिम् आप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमां शरति निःस्पृहः निर्ममो स शान्तिम् अधिगच्छति एष ब्रह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्याम् अन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। Chapter 3 Karma Yoga. Arjunovacha jayasi chet karmanasते mata buddhirjanardhana tat kim karmani gore mam नियोजयसि केशव व्यामिश्रेणे वाक्येन बुद्धिं मोहयसि वमे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघा ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समाधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठाति कर्मकृत् कार्यति ह्यवशः कर्म सर्वः प्रकृति जयद्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः उच्यते। यस्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रिये कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्मत्वं कर्म ज्यायो हि कर्मणः शरीरयात्रा अपि च ते न प्रसिद्ध्येत कर्मणः यज्ञार्थात् कर्मणो अन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर। सह यज्ञा प्रजा सृष्ट्वा पुरोवाचा प्रजापतिः अनेन प्रसविष्याद्वं येष वोस्त्विष्ट कामधुक् देवान् भावयतानेन ते देव भावयन्तु वः परस्परं भवायन्तः श्रेय परम् अवाप्स्यतः। निस्तान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् अप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः। यज्ञाशिष्टाशिनः शन्तो मुच्यन्ते सर्वकल्बिषैः भुञ्जते ते भोगं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अगायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मारतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः तस्मात् असक्त सततं कार्यं कर्म समाचर असक्तो हि अचरन् कर्म परम् आप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्राहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यद् आचरति श्रेष्ठस्तत्तद् एवेतरो जनाः स यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते न मे पर्तास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि हि अहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सिदेयुरिमे लोका न कुर्यं कर्म चेदहं शङ्करस्य च कर्ता स्यान् उपहन्यम् इम प्रजाः सक्ता कर्माण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांसतः शक्ताश्चिकीर्षोर्लोक संग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्त समाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणगुणेषु वर्तान्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मषु तान् अकृच्छ्नाविदो मन्दान् कृच्छ्नाविन्नार्चालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतस निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः यमे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो न शूयन्तो मुच्यन्ते तेऽपि कर्मभिः एत्वत्तेते अभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् अचेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियासीन्द्रियास्यार्थे रागद्वेषोऽपि वस्थितौ तयोर्नवशम् आगच्छेत् तौ हि अस्य परिपन्थिनौ
श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुस्थितात् स्वधर्मे निधनं श्रेय परो धर्म भयावहः। अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन् अपि वार्ष्णेय बलात् इव नियोजितः। श्रीभगवान् उवाच कामेश क्रोधेश रजोगुणसमुद्भव महाशनो महापाप्मा विद्येन मिह वैरिणम् धूमेन व्रियते वनेर्यथा दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिर् अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानम् आवृत्य देहिनम् तस्मात् त्वम् इन्द्रियाणि आदौ नियम्य परतर्षभ आत्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्याहुर् इन्द्रियेभ्यः परमं मनः अनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्थाभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामं रूपं दुराशदम्। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। Chapter 4 Transcendental Knowledge. श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवान् अहमव्ययं तस्मान् मनवे प्राह मनुरीक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः स कालिनेह महता योगो नश्च परन्तप स एवायं मया तेद्य योग प्रोक्त पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हि एतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथम् एतद् जानीयं त्वम् आदौ प्रोक्तवान् इति। श्री भगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन पीतरागभया क्रोध मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तां सतैव भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मां यो विजानाति कर्मभिर्न सबध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तकृत्स्न कर्मकृत् यस्य सर्वे समारंभ काम संकल्प वर्जितः ज्ञानाग्नि दग्ध कर्माणां तमाहो पंडितं बुधः त्यक्त्वा कर्म फलासंगं नित्य तृप्तो निराश्रयः कर्मणि अभिप्रवृत्तोऽपि नैव किंचित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्व परिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छा लाभ संतुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसंगस्य मुक्तस्य ज्ञानावस्थितचेतसा यज्ञाय चरतः कर्म समाग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर् ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञे नैवोपजुह्वति श्रोत्रदीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणि इंद्रिय कर्माणि प्राण कर्माणि चापरे आत्मसंयम योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्य यज्ञ तपो यज्ञ योग यज्ञ सदापरे स्वाध्याय ज्ञान यज्ञाश्च यतयः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तदापरे प्राणपानगतिरुद्ध्वा प्राणायामापरायणः अपरेण्यदाहार प्राणान् प्राणेषु जुह्वति सर्वेऽपि एते यज्ञविदो यज्ञक्षपितकल्मिषः यज्ञशिस्तामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकस्य अयज्ञस्य कूतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा विदता ब्रह्मणो मुखे कर्मजन् विदितं सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञान यज्ञा परन्तप सर्वं कर्म पार्थ ज्ञाने परिसमाप्यते
तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उपदीक्ष्यन्ति ते ज्ञानं यज्ञस्तत्त्वदर्शिनः यज्ञत्वान पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतानि शेषाणि द्रक्ष्यासि आत्मनि यतो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजीनं सन्तरिष्यसि तथैतांसि संसिदोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रं ह्य विद्यते तत्स्वयं योगसंसिद्ध कालेनात्मनि विन्दति श्रद्धवालवते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानासञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हृत्स्थं ज्ञानसिनात्मनः चित्मैनं संशयं योगम् अत्तिष्ठोत्तिष्ठ भारत हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे Chapter 5 Karma Yoga Action and Krishna Consciousness Arjuna Vacha Sannyasam Karmanam Krishna Punaryogam Cha Samshasi Yachreyorekam Tanne Bruhi Sunuschitam Shri Bhagavan Vacha Sannyasa Karma Yogascha Nishreyasa Karabhavo Tayostu Karma Sannyasat Karma Yogo Vishishyate ज्ञेय स नित्य सन्यासी योन द्वेष्टि न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्य युगौ पृथग्बालः प्रवदन्ति न पंडिताः एकम् अपि आस्थिता सम्यक् उभयोर्विन्दते फलं यत् सांख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च युक्तं च यः पश्यति स पश्यति सन्यासस्तु महाबाहो दुःखम् आप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन् अपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्माण्यादाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिना कर्म कुर्वन्ति संगं त्यक्त्वा आत्मशुद्धये युक्तकर्म फलं त्यक्त्वा शान्तिम् आप्नोति नैष्ठिकम् अयुक्त कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ति सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तद् अज्ञानं येषां नाशितमात्मनः तेषामादित्ययज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मनस्तद्निष्ठस्तत्परायणः गच्छन्ति अपुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनय सम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिता समदर्शिनः इहैव तैर्जितसर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्राह्मणिते स्थिताः न प्रहर्षेत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद्ब्राह्मणे स्थितः बाह्यस्पर्शेषु शक्तात्मा विन्दति आत्मन्यत् सुखं स ब्रह्मयोग युक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनयेव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः शोधुं प्राक्शरीरविमोक्षणात् कामक्रोधभवं वेगं स युक्तः स सुखी नरः योऽन्तःसुखो अन्तरारामस्तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषय क्षीणकल्मषः छिन्नाद्वैतैरात्मानः सर्वभूतहिते रतः कामक्रोध विमुक्तानां यतीतं यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनं स्पर्शन् कृत्वा बहिर्बाह्यं चक्षुश्चैवान्तरे भ्रुः प्राणापानौ समो कृत्वा नासभ्यन्तरचारिणो यतेन्द्रिया मनो बुद्धिर्मुनिर्मोक्षपरायणः विगत्ये चाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकं महेश्वरं सुहृदां सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे Chapter 6 Dhyana Yoga Shri Bhagavan Vacha Anashrita Karma Phalam Karyam Karma Karotyah Sannyasi Cha Yogi Cha Niragnir Cha Nacha Chakriyah Sannyasam Iti Prahur Yogam Tam Vidhi Pandava Nahi Asanyasta Sankalpo Yogi Bhavataskaschana Arurukshor Muni Yogam Karma Karanamuchyate Yoga Rodasya Tasyaiva Sama Karanamuchyate
यदा हीनेन्द्रियार्थेषु न कर्मष्वनु सज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उदरेदात्मनात्मानमात्मानमवसादेत् आत्मैव ह्यात्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनः जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुखदुःखेषु तथा मानवमानयो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इति युच्यते योगी समलोष्टाश्मकाञ्चनः सूरन्मित्रार्युदासीन मध्यस्थाद्वेषबन्धुषो साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जित सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचो देशे प्रतिष्ठाप्य स्थिरम् आसनमात्मनः नाति उच्छ्रितं नाति नीचं शैलाजीन कुशोत्तरं तत्रैकाग्रं मनः कृत्वा यथा चित्तेन्द्रियक्रियः उपाविश्यासने युञ्ज्यात् योगम् आत्मविशुद्धये समं काय शिरोग्रीवं धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्तासीतमत्परः युञ्जन्नेवं सदात्मानं योगी नेतमानसः शान्तिं निर्वाणपरमां मत्संस्थं नधिगच्छति नात्यश्नस्तस्तु योगोऽस्ति नैचैकान्तम् अनश्नतः न चाति स्वप्नशीलस्य जागर्तो नैव चार्जुन युक्ताहारे विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनीतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इति युच्यते तदा यदा दीपो निवतस्थो नेङ्गते सोपमा स्मृता योगिनो यदा चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखम् अत्यान्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं तथा यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसंयतं स निश्चयेन योक्तव्यो योगनिर्विण्णचेतसा सङ्कल्पप्रभवन् कामं त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्यधृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येवावशं नयेत् प्रशान्तमनसं येनं योगिनां सुखोत्तमम् उपैति शान्तरदशं ब्रह्मभूतं कल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजति एकत्वमस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपम्येन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यादि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्ता साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थिरं चञ्चलं हि मनः कृष्णा प्रमादी बलवदृढं तस्याहं निग्रहं मन्ये वायुरीवासु दुष्करं श्रीभगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मनो योगो दुष्प्राप इति नियमतिः मस्यात्मना तु यतता सत्यो वक्तुमुपायतः अर्जुनोवाच यदि श्रद्धयोपेतो योगाच्चरति मानसः अप्राप्य योगसंसिद्धं कां गतिं कृष्ण गच्छति तच्चिन्नो भयविभ्रष्टश्चिन्नाभ्रम् इव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणा प्रतिः एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वदन्यः संशयास्यास्य चेता न हि उपपद्यते श्रीभगवान् उवाच पार्थ नैवेह नामोऽत्र विनशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतं लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनम् एव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूय संसिद्धौ कुरुनन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परं गतिं तपास्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भव अर्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मताः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे Chapter 7 Knowledge of the Absolute.
श्रीभगवानुवाच मय्यासक्तमना पार्थ योगं युञ्जन्मदाश्रयः असंशयं समाग्रं मां यथा ज्ञासी तच्चृणु ज्ञानं तेऽहं स विज्ञानम् इदं वक्ष्यामि शेषतः यज्ञात्वा नेह भूयो ज्ञातव्यम् अविशिष्यते मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टा अपरेयमितस्त्वन्यं प्रकृतिमिति मे परां जीवभूतां महाबाहो येदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मता परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिशो धियो प्रणवः सर्ववेदेषु शब्दके पौरुषं ऋषु पुण्यो गन्ध पृथिव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामराग विवर्जितं धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभा यचैव सात्विका भाव रजसास्तमसाश्रये मत्तैव चितान् विद्धि नत्वाहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेवि सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमम् अव्ययम् दैवी हय्येषु गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमः मया पृथा ज्ञानासुरं वाममासुतः चतुर्विधा भजन्ते मां जना सुकृतिनो अर्जुन अर्थो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यार्थम् अहं स च मम प्रियः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स युक्तात्मा माम् एवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभः कामस्तस्य हृतज्ञानः प्रपद्यन्ते अन्यदेवताः तं नियममास्थाय प्रकृत्या नियता स्वया यो यं तनो भक्ता श्रद्धया अर्चितमिच्छति तस्याचलं श्रद्धं तामेव विददाम्यहं स तया श्रद्धया युक्तास्तस्याराधनमातरे लभते च ततः कामन् मायैव वीतान् अन्तवत्तु फलं तेषां तद्भवति अल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम् अबुद्धयः परं भावमजानन्तो ममाव्ययम् अनुत्तमं नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषु समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यदन्ति ये ते ब्रह्म तद्विदु कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदु प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे Chapter 8 Attaining the Supreme अर्जुनोवाच किं तद् ब्रह्म किम् आध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नेतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्ग कर्म संयतः अधिभूतं क्षरो भाव पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतं वर अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं वापि स्मरन् भावं त्यजत्यन्तकलेवरं तं एवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पिता मनोबुद्धिर्मामेवैष संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कवीन् पुराणमनुशासितारं मनोरनीशं शमनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमवेश सम्यक् सदं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये
सर्वद्वाराणि संयम्य मनोहृदि निरुद्य च मूर्ध्नि आध्यात्मनं प्राणम् आस्थितो योगधारणम् ओमिति एकक्षरं ब्रह्म व्याहरन् माम् अनुस्मरन् यः प्रयातीति जन्देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मा भुवनालोका पुनरावर्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तं हर्यद्ब्रह्मणो विदुः रात्रियुगसहस्रन्तं ते होरात्रविदो जनाः अव्यक्ताद्यक्तयः सर्वा प्रभवन्ति हरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसम्यके भूतग्रामस एवायं भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवति हरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इति युक्तस्तामाहो परमां गतिं यं प्राप्य निवर्तन्ते तद्धाम परमं मम पुरुषः स परापार्थ भक्त्या लभ्यस्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्ला षण्मास उत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्म ब्रह्म विदो जनाः धूमो रात्रिस्तथा कृष्णा सन्मास दक्षिणायनं तत्र चन्द्रांशं ज्योतिर्योगी प्राप्य निवर्तते शुक्ल कृष्णे गति हेते जगतः शाश्वते मते एकया यतेनावृत्तम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जनन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे Chapter 9, the most confidential knowledge. Shri Bhagavan Uvacha idam tu te guhyatamam pravakshyamen suyave jnanam vijnana sahitam yajnatva mokshase shubhat rajavidya rajaguhyam pavitram idamuttamam pratyakshaavagamam dharmyam susukam gartum abhyayam ashraddadana purusha dharmasyasya parantapa aprapya mam nivartante mrityu samsara vartani maya tadam idam sarvam jagat avyaktamurtina vatsani sarvabhutani न चाहम देशवस्थितः न च मत्स्थानि भूतानि पश्यम्ये योगमेश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथा आकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानि चुपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकं कल्पक्षये पुनस्थानि कल्पादो विसृजाम्यहं प्रकृतिं स्वामवस्थभ्य विसृजामि पुनः पुनः भूतग्रामम्यं कृष्णम् अवशं प्रकृतेर्वशात् न च मां तानि सर्वकर्माणि निबध्नन्ति धनञ्जय उदासीन वदासीनमसक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोगाशा मोगकर्माणो मोगज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रुताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नश्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये जन्तो माम् उपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं यज्ञः स्वदाहम् अहम् औषधं मन्त्रोऽहम् अहमेवाज्यम् अहम् अग्निरहं हुतं पिताहम् अस्य जगतो माता दाता पितामहः वेद्यं पवित्रमोङ्कार ऋक्साम यजुरेव च गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निदानं बीजमव्ययं तपाम्यहम् अहं वर्षं निगृह्णामि उत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहम् अर्जुन त्रैविध्यमां सोमपापूत पाप यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकाम लभन्ते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्ति अविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातस्य व्यन्तिते यान्ति देवा व्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूते च
यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्ति उपाहृतम् अश्नामि प्रियदात्मनः। यत्करोषि यदश्नासि यज्जोषि ददासि यत् तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणम्। शुभाशुभो फलैरेव मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो माम् उपैष्यसि। समोहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम्। अपि चेत् दुराचारो भजते माम् अनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः। क्षिप्रं भवति धर्मात्मा शाश्वत शान्तिर्निगच्छति कौन्तेय प्रतिजानीहि नामे भक्ता प्रणश्यति। मां हि पार्थ व्यवाश्रित्य येऽपि स्युः पापयोनयः श्रियो वैश्यसतो शूद्रस्तेऽपि यान्ति परं गतिम्। किं पुनर्ब्राह्मणा पुण्या भक्तराजर्षयः सदा अनित्यं सुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भावमद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि उक्त्वैवम् आत्मना मत्परायणः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। Chapter 10 The Opulence of the Absolute. Shri Bhagavan Uvacha भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुसुरागणा प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेति लोकमहेश्वरमसम्मूढसमर्थ्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं दमः समः सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता तुष्टिस्तपोधानं यशो यशः भवन्ति भावभूतानां मत एव पृथग्विधः। महर्षये सप्त पूर्वे चत्वारो मनवस्तथा मद्भाव मनसा जाता येषां लोक इमा प्रजाः एतं विभूतिं योगं च मम यो वेति तत्त्वतः स विकल्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभो मतः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधभावसमन्विताः मच्चित्तमद्गता प्राणबोधयन्ता परस्परं गतायन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयन्ति ते तेषमेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्तो ज्ञानदीपेन बाष्पतः। The Chaturshloki of Bhagavad Gita 8, 9, 10, 11 of chapter 10. अर्जुनोवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं नित्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षीर्नारदस्तथासितो देवलो व्यास स्वयं चैव ब्रवीष्मि सर्वम् एतद्ऋतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देव न दानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते वक्तुम् अर्हस्य शेषेण दिव्य हि आत्मविभूतयः याभिर्विभूतिभिर्लोकान् इमं स्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तोऽसि भगवान् मया विस्तरेण आत्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्री भगवान् उवाच हन्तके कथयिष्यामि दिव्या हि आत्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नश्यन्तो विस्तरस्य मे अहम् आत्मगुणाकेश सर्वभूतस्य स्थितः अहम् आदिश्च मध्यं च भूतानामन्ते एव च आदित्यानाम् अहं विष्णुर्ज्योतिषामविरंशुमान् मारीचीर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां समवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षराक्षसां वसुनां पावकश्चास्मि मेरुशिखरिणीमहं पुरोदशां समुख्यां मां विद्धि पार्थ बृहस्पतिं सेनानीनमहं स्कन्द सर्वसामस्मि सागरः महर्षीणां भृगुरहं गिरम् अस्मि एकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमाश्वानं विद्येऽहम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नरणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि सङ्गन्दर्पः सर्पाणामस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणाम् अर्वचास्मि यम संयमतामहं प्रह्लादाश्चास्मि दैत्यानां कालकल्लायतामहं मृगाणां च मृगेन्द्रोऽहं वैनातेयश्च पक्षिणां पावनः पवतमस्मि रामशास्त्रकृतमहं जशानं मकरश्चास्मि श्रोतसम् अस्मि जानवी सर्गाणामतिरन्तश्च मध्यं चैवाहमर्जुनाद्यात्मा विद्यानां पादः प्रवदतामहम् अक्षराणामकरोऽस्मि द्वन्द्वः सामसिकस्य च अहम् एव क्षय कालो दाताहं विश्वतो मुखः
मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीर्वाक्षनारीणम् स्मृतिर्मेधा धृति क्षमा बृहत्साम तथा नाम गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामपि अहं व्यास कवीनाम् उशना कविः दण्डोदमयतामस्मि निधिरस्मि जिगीषितं मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानावतमहं यच्चापि सर्वभूतानां बीजं तदहम् अर्जुन न तदस्ति विना यत्स्यान् मायाभूतं चराचरम् नातोऽस्ति मम दिव्यानां विभूतीनं परन्तप एष त्वदेशतः प्रोक्तो विभूतिर्विस्तरो मया यद्यद्विभूतिमत्सर्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत् मम तेजोंससम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विस्थाव्यम् इदं कृत्स्नम् एकं सेन सदो जगत् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे Chapter 11 Universal Form अर्जुन उवाच मत् अनुग्राह्य परमं गुह्यम् अध्यात्म संगीतं यत् प्रयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतो विस्तरसो मया त्वतः कमलपुत्राक्ष महात्म्यम् अपि चाव्ययम् एवम् एतत् यज्ञनाथत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शय आत्मानमव्ययम् श्रीभगवान् उवाच पश्य मे पार्थ रूपाणि शतशोह्य सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहूनि अदृष्टपूर्वाणि पश्यश्चार्याणि भारत एकस्तं जगत्कृष्णं पश्यद्य सचराचरं मम देहे गुडाकेश यच्चान्यद् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्यं मे योगमैश्वरम् सञ्जोवाच एवं युक्त्वा ततो राजन्महायोगेश्वरो हरिः दर्शयम् आसपार्काय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेक दिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याम्बरधरं दिव्यगण्डानुलेपनं सर्व आश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेदुपपदुत्थिता यदि भासदृशी सा स्यात् भासस्तयमात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभुक्तम् अनेकदा अवश्यद्देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टो हृष्टरोमधनञ्जया प्रणम्य शिरसा देवं कृताञ्जलिरभासत अर्जुन उवाच पश्य मे देवांस्तव देवगेहे सर्वां सदा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषीं च सर्वानुरगां च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपं नन्दं न मद्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप कीर्तीनां गणिनां चक्रिणं च तेजो ऋषीं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्ताद् दीप्तानलार्काद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वम् अव्यय शाश्वता धर्मगुप्ता सनातनस्त्वां पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं च शूर्यनेत्रं पश्यामि त्वां दीप्तहुतासवक्त्रं स्वतेजसा विश्वमिदं तपन्तं ध्यायवा मृत्योरिदम् अन्तरं हि व्याप्तां त्वयैकेन दिशश्च सर्वः दृष्ट्वा अद्भुतं रूपम् उग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मान् अमीहि त्वां स्वरसङ्गा विशन्ति केचिद्भीता प्रञ्जलयो घ्नन्ति स्वस्तीति उक्त्वा महर्षि सिद्धसङ्गा स्तुवन्ति त्वं स्तुतिभिः पुष्कलाभिः रुद्रादित्यवसवो ये च साध्या विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मितश्चैव सर्वे रूपं महाते बहुवक्त्रनेत्रं महाबाहो बहुरूपादं बहुधरं बहुदंस्रकरालं दृष्ट्वा लोका प्रव्यथितस्तदाहं नाभस्पृशं दित्तम् अनेकवर्णं व्यताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं च विन्दामि शमं च विष्णु दंश्रकराणि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास
अमी च त्वं धार्तराष्ट्रस्य पुत्रः सर्वे सहैवावानि बलसङ्गैः भीष्मो द्रोणसुता पुत्रस्तथासौ सह स्मदीयैरपि योधमुखे वक्त्राणि ते त्वा रमाणा विशन्ति दंष्ट्रा करालानि भयानुकानि केचित् विलाग्ना दशनान्तरेषु सन्दर्श्यन्ते चूर्णितैरुत्तमङ्गैः यथा नदीनं बहवोऽम्बुवेगैः शुद्धमुद्रमेवाभिमुखद्रवन्ति तदा तवामि नरलोकवीर विशन्ति वक्त्राणि विज्वलन्ति यदा प्रदीप्तं ज्वलनं पतङ्ग विशन्ति नाशाय समृद्धवेग तथैव नाशाय विशन्ति लोकास्तवापि वक्त्राणि समवृद्धवेगा लेलीयसे समनः समन्तात् लोकान् समाग्रन् वदनैर्ज्वलद्भिः तेजोभिरपूर्य जगत् समाग्रं भाषस्तवोग्र प्रतमन्ति विष्णुम् आख्याहिमिको भवान् उग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि वन्तमाद्यं नहि प्रजानामि तव प्रवृत्तिम् श्रीभगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः रतेऽपि त्वं न भविष्यन्ति सर्वे योऽवस्थितः प्रतिहनिकेषु योधाः तस्मात्मुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यमपि योधवीरान् मया हतं स्वं जहिमा व्यतिष्ठा युध्यस्व जेतासि रणे सवर्त्मान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमना किरीति नमस्कृत्वा भूय एवाह कृष्णं स गद्गदं भीतभीता प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहर्षात्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः तस्माच्च तेनानमरेन् महात्मन् गरीयसे ब्रह्मणोऽपि आदिकर्त्रे अनन्तदेवान् जगन्निवास त्वमक्षरं सतसत्तत्परं यत् त्वमादिदेव पुरुषः पुराणः स्वमस्य विश्वस्य परं निधानम् एतासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्क प्रजापतिस्त्वां प्रतिपीतमानस्महश्च नमो नमस्ते सुसहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रथमं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानातमहिमानं तवेदं माया प्रमादात् प्रणयेन वापि यच्चावहासार्थमहत्कृतोषि विहारशय्यासनभोजनेषु एकोतव्यापच्युत तत्समक्षं तच्छामि ये त्वमहमप्रमेयम् पीतासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्हृयान् न त्वत्समोऽस्ति अभ्यधिककुतोऽन्यो लोकत्रये प्रियप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादे त्वम् अहम् ईशं विद्यं पितेव पुत्रस्य सखेव सख्यु प्रिया प्रियायार्हसि देव शोधुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुम् अहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवान् उवाच मय्या प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं जन्मे त्वदन्येन दृष्टपूर्वं न वेदयज्ञातेनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्याहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीराम् माते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिति न मेदं व्यापेत विप्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इति अर्जुनं वासुदेवस्तुक्त्वा स्वकं रूपं दर्शयन् अशभूयः आश्वासयम् आश च भीतं येनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सच्चेता प्रकृतिं गतः श्रीभगवान् उवाच सुदूरदर्शमिदं रूपं दृष्टवान् असि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्जया साख्य एवं विदो द्रष्टुं दृष्टवान् असि मां यथा भक्त्या त्वनन्यया सख्या अहम् एवं विदो अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गो विवर्जितः निर्वैर सर्वभूतेषु यसमामीति पाण्डव हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे
Chapter 12, devotional service. Arjuna Vacha, Evam Satadukta, Ye Bhaktasvam Padyupasate, Ejapaksharam Abhyaktam, Tesham Ke Yugavitamah. Shri Bhagavan Vacha, Maya Veshamano, Ye Mam Nitya Yukta Upasate, Shraddaya Pariyopeta, Stame Yukta Momatah, Yetvaksharam Manidisyam Vyaktam Padyupasate, Sarvatragam Chintyam Cha Kutastam Machalam Dhruvam, Sanniyam Yendriya Gramam, Sarvatra Samabuddhaya, Te Prapnuvanti Mameva, Sarvabhuta Hiterataha, Kleshodikatarasteisham, Avyakta Sakta Chetasam, Avyakta hi Katir Dukham, Dehavat Viravapyate, Etu Sarvani Karmani, Mai Sanyasya Matparah, Ananyena Yogena, Mam Jayanta Upasate, Teshamaham Samuddarta, Mrityu Samsara Sagarat, Bhavami Nachirat Partha, Maya Veshita Chetasam, Mayeva Manadatsva, Mai Buddhim Nivesha, Nivasishyasi Mayeva, Ata Urdvam Samsheha, Ata Chittam Samadatum Nashiknoshi Mai Siram Abhyasa Yogena Tato Mam Chaptum Dhananjaya, Abhyasepya Samartosi Matkarma Paramo Bhava, Madartam Abhikarmani Kurvan Siddhim Vapshasi, Adaitat Abhyashaktosi Kartum Madhyogam Sarva Karma Phalatyagam Tata Kuru Yatatmavan. Shreyo hi jnanam abhyasat jnana dhyanam vishishyate dhyanat karma phalatyagasthyaga chadhyanantaram adveshta sarva bhutana maitraha karuna eva cha nirmamo nirahankarah samadukha sukakshmi santushta satatam yogi yatatma drida nischayah mayarpita mano buddhir yomad bhakta same priyah yasmano dujite loko lokano dujite chayah harshamarshava yodvege moya sachame priyah anapeksha shuchi daksha udasino gatavyatah सर्वारंभ परित्यागी यो मद्भक्त समे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्य समे प्रियः समशत्रो च मित्रे च तदा मानपमानयो शीतोष्णा सुख दुःखेषु समसंग विवर्जितः तुल्यनिन्दस्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेत स्थिरमतिर् भक्तिमान्ये प्रियो नरः यदुधर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धा दानमत्परम भक्तास्तेतीव मे प्रियाः Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Chapter 13, Nature, the Enjoyer and Consciousness. Arjuna Vacha, Prakritim Purusham Chaiva, Kshetram Kshetragyamevacha, Etad Veditamicchami, Jnanam Nyayam Chikeshava, Shri Bhagavan Vacha, Idam Shariram Kaunteya, Kshetramidya Vidiyate, Etad Yo Veditam Prahu, Kshetra इति तद्विदः क्षेत्रज्ञां चापिमां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञो ज्ञानं मतं मम तत्क्षेत्रं यच्च यदृच्च यत् विकारी यतश्च यत् स च यो यत् प्रभवश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमाद्भिर्विनिश्चितैः महाभूतानि हंकारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चच्छेन्द्रियगोचराः इच्छद्वेष सुख दुःखं सङ्गातश्चेन चेतनाद्धतिः एतत् क्षेत्रं समासेन स विकारम् उदाहृतम् अमानित्वं मदम्बित्वम् अहिंसा शान्तिरार्जम् आचर्योपासनं शौचं स्थैर्यम् आत्मविनिग्रह इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् आसक्तिरनुविश्वङ्गः पुत्रधाराग्रहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टो भवतिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरातिर्जनसंशति अध्यात्मज्ञाननित्यत्वं ज्ञान तत्त्वज्ञानार्थदर्शनम् एता ज्ञानम् इति प्रोक्तम् ज्ञानं यत् अतोऽन्यथा ज्ञेयं यत् तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नाशदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षीक्षरो मुखं सर्वतः श्रुतिमाल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् अविज्ञेयं दूरं चाङ्किते च तत् अविभक्तं च भूतेषु विभक्तम् इव च स्थितं भूतभर्तृ च तज्ज्ञेयं प्रशिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तस्मा परम् उच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्ता एतद्विज्ञाय मद्भवायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारं च गुणांश्चैव विद्धि प्रकृतिः सम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थोऽस्ति भुङ्क्ते प्रकृतिजान् गुणान्
कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मषु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषप्रः य एवं वेति पुरुषं प्रकृतिं च गुणैः सह सर्वतः वर्तमानोऽपि न स भूयोऽपि जायते ध्यायानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेनम् अजानन्तः श्रुत्वान्यभ्येन उपासते इतरन्त्येव मृत्युं श्रुतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रसमायोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति न पश्यति समं पश्यन् हि सर्वत्र समावस्थितुमीश्वरं न हिनस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायम् अव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यदा सर्वं गतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यदा प्राकश्यति एककृत्स्नं लोकम् इमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे Chapter 14, the three modes of material nature. Shri Bhagavan Vacha Param Bhuya Pravakshami Jnananam Jnanamuttamam Yajñātva Munaya Sarve Param Siddhim Iho Gataha Idam Jnanam Upashritya Mama Sadharmyam Agataha Sargepi Nopajayante Pralayena Vyadanti Cha Mama Yonir Mahad Brahma Tasmin Garbham Dadamiham Sambhava Sarva Bhutanam Tato Bhavati Bharata Sarva Yonichu Kaunteya Murteya Sambhavantiya Tasam Brahma Mahad Yonir Aham Bija Pradapita सत्वं रजस्तमा इति गुण प्रकृति संभव निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकम् अनामयं सुख संगेन वदनाति ज्ञान संगेन चानघा रजोरागात्मिकं विद्धि तृष्ण संग समुद्भवं तन्निबध्नन्ति कौन्तेय कर्म संगेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राहे तन्निबध्नाति भारत सत्वं सुखे संजयति रज कर्माणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे संजयत्युता रजस्तमश्च भूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्ततः सर्वद्वारेषु देहेऽस्मिन् प्रकाशोपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युता लोभप्रवृत्तिरारम्भ कर्माणाम् असमस्पृह रजस्येतान्ति तमजायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोहेव च तमसेतानि जायन्ते विवृद्धे गुरुनन्दन योग सत्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्मा वितां लोकान् अमलन् प्रतिपद्यते रजसी प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढा योनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमाद मोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसः जगन्य गुणवृत्त्यस्त अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा पश्यति गुणेभ्यश्च परं वेति मद्भावं स अधिगच्छति गुणानेतानतीत्यात्रेन् देहे देह समुद्भवान् जन्म मृत्यु जरा दुःखे विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अतितो भवति प्रभो किम् आचरः कथं चैतां त्रिगुणान् अतिवर्तते श्री भगवान वाच प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचल्यते गुणा वर्तन्त हि एवं यो वतिष्ठति निङ्गते समदुःखे सुखे कृत्वा समालोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्य निन्दात्म संस्तुतिः मानपामनयोस्तुल्यो मित्रादिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः सूच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीते तान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. Chapter 15, the yoga of the supreme person.
श्रीभगवान् उवाच ऊर्ध्वमूलमदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अजश्चोर्ध्वं प्रशितस्तस्य साख्या गुणा प्रवृद्धा विषयप्रवालः अजश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न जाद्यत च सम्प्रतिष्ठा अश्वत्थमेनं शिवरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गताना निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसृता पुराणी निर्वाणमोहाजितसङ्गदोषाद्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्तैः सुखदुःखसंज्ञैर्गच्छन्त्यमूढा पदमव्ययं तत् न तद्भास्यते सूर्यो न शशाङ्को न पावकः यद्गत्वा निवर्तन्ते तद्धाम परमं मम अयिवांशो जीवलोके जीवभूता सनातनः मनसस्तानीन्द्रियाणि प्रकृतिः स्थानि कर्षति शरीरं यदवाप्नोति यच्चापि उत्क्रमतीश्वरः हृदि त्वैतानि संयाति वायुर्गन्धानि वाशयत् श्रोत्रं चक्षुः स्पर्शनं च रसनं ग्रहणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उक्त्रमन्तं स्थितं वापि भुञ्जनं वा गुणान्वितं विमूढ पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्ति आत्मनेव स्थितं यतन्तोऽपि कृतात्मानो नैनं पश्यन्ति चेतसः यदादित्यगतं तेजो जगद्भास्यते अखिलं यच्चन्द्रांसि यच्चाग्नौ तत्तेजो विनिमामकं गामविश्य भूतानि धरायामि अहमोजसा पुष्णामि जोषधि सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्रपन्न समायुक्ता पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मथ स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वामिमो पुरुषौ लोके क्षरश्चाक्षुरेव च क्षरः सर्वाणि भूतानि कुतस्थोऽक्षरोच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेति उदाहृतः य लोकोत्रयमाविश्य बिभर्ति यव्ये ईश्वरः यस्माक्षरम् अतीतोऽयम् अक्षरत् अपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढो जनाति पुरुषोत्तमः स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदम् उक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृताकृत्यश्च भारत हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. Chapter 16, The Divine and the Demonic Natures. Shri Bhagavan Vacha अभयं सत्त्वसं शुद्धिर्ज्ञान योग व्यवस्थितिः दानं दमश्चैज्ञश्च स्वाध्यायस्तपमर्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैक्षुणं धाय भूत्वेषु लोलुप्त्वं मार्दवं ह्रीरचापलं तेजक्षमा धृति शौचमद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भोदर्पोऽभिमानश्च क्रोधः परुष्यमेव च ज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबधाय सुरीमता माशुजा सम्पदं देवीम् अभिजातोऽसि पाण्डव द्वौ भूते सर्गौ लोकेऽस्मिन् दैवासुरेव च दैवो विस्तरसः प्रोक्ता सुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनानां विदुर् आसुरः न शौचं नापि न चाचारो न सत्यं तेषु उच्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्पर सम्भूतं किमन्यत् कर्म कामहैतुकम् एतं दृष्टिमवस्तभ्य नस्तात्मनो अल्पबुद्धयः प्रभवन्ति उग्रकर्माण क्षाया जगतो हिताः काममाश्रित्य दुष्पूरं दम्भा मानवदान्वितः मोहात् गृहीत्वा शतग्रहान् प्रवर्तन्ते शुचिव्रताः चिन्तम् अपरिमेयां च प्रलयान्तमुपाश्रितः कामपभोगपरमाये तावदिति निश्चितः आशापाशशतैर्बद्धा कामक्रोधपरायणः इहन्ते कामभोगर्थम् अन्यायेनार्थ संचयन् इदं मध्यमया लब्धम् इमं प्राप्स्ये पुनोरथम् इदम् अस्तिदम् अपि मे भविष्यन्ति पुनर्धनम् असो मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी आद्यो विनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिस्य इति यज्ञानविमोहिताः अनेकचित्तविभ्रान्त मोहजालसमावृतः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितस्तब्धा धनमानमदान्वितः यजन्ते मम यज्ञैस्ते दम्भेना विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रितः मदात्मा परदेहेषु प्रद्विषन्तोऽभ्यसूयकः तन्नहं द्विषता क्रूरन् संसारेषु नराधमन् क्षिपमि अजस्रमशुभन् अश्रुषवेव योनिषु
आसुरीं योनिमापन्न मूढजन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ति यदामं गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः काम क्रोध तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्त कौन्तेय तमो द्वारे त्रिभिर्नरैः अचरति आत्मनः श्रेयसतो ततो याति परां गतिं यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शस्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितो ज्ञात्वा शस्त्रविधानोक्तं कर्म कर्तुं इहार्हसि हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे Chapter 17, the divisions of faith. Arjuna Vacha, Ye Shastra Vidimutsrijya, Yajante Shraddhayanvitaha, Tesham Nishtatuka Krishna Sattvam Mahorajastamah. Shri Bhagavan Vacha, Trivida Bhavati Shraddha, Tehinam Swabhavaja, Satvike Rajasi Jeva, Tamasi, Chetitam Shruno, Sattvanurupa Sarvasya, Shraddha Bhavati Bharata, Shraddham Mayoyam Purusho. यो यच्छ्रद्धा सवे सह यजन्ते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतागणान् चान्ये यजन्ते तमसा जनाः आशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकार संयुक्ता कामरोगबलन्विताः कर्षयन्तः शरीरस्थं भूतग्रामं चेतसः मां चैवान्तः शरीरस्थं तं विद्यसुरा निश्चयन् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदमिमं शृणु आयुसत्त्वबला आरोग्य सुखप्रीति विवर्धनः रस्यः स्निग्धस्थिरा हृद्याहार सात्विका प्रियः कत्वं ललवानात्युष्ण तीक्ष्णा रुक्षविदान्यनः आहार राजसस्येस्त दुःख शोकमय प्रभु प्रदाः यदायामं गता रसं पुति पद्यूषितं चेत् उच्छिष्टमपि चामेद्यं भोजानां तमसा प्रियम् अफलाकांक्षिवीर्यज्ञो विधिदिष्टो य युज्यते यस्तव्यं येवेति मनः समाधाय न सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यत्येव रतः श्रेष्ठ तज्ज्ञानं विधिराजसं विधिहीनम् अश्रुस्थानं मन्त्राहीनम् अदक्षिणं श्रद्धाविरहितं यज्ञां तामसं परिचक्षते देवद्विजगुरु प्रज्ञा पूजानां शौचमार्जवं ब्रह्मचर्यम् अहिंसा च शरीरं तपोच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियं हितं च यत् स्वाध्यायाभ्यासनं चैव स्वयं वन्वान्मयं तपोच्यते मनप्रसाद सौम्यत्वं मौनम् आत्मविनिग्रह भावसंशुद्धित्येतत् तपोमानसमुच्यते श्रद्धाय परयो तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमान पूजार्थं तपोदम्बेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमाध्रुवं मूढग्राहेणात्मनो यत् विराय क्रियते तपः परस्योत् साधनार्थं वा तत्तामसम् उदाहृतं ततव्यम् इति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्यापकारार्थं फलं विद्युस्व वा पुनः दीयते च परिक्लिष्टं तद्दानं रजसं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दिव्यते असत्कृत्नम् अवाज्ञातं तत्तामसम् उदाहृतम् ओम तत्सत् इति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणस्तेन वेदश्च यज्ञाश्च विहिता पुरा तस्मादोऽपि उदाहृत्य यज्ञ दान तपक्रियः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनं तदिपि अनाभिसन्धाय फलं यज्ञ तपक्रियः दानकृत्यश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सत् इति एतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्द पार्थ उच्यते यज्ञे तपसि दाने च स्थिति सत् इति चोच्यते कर्म चैव तत् अर्थीयं सदति एव विधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असत् इति उच्यते पार्थ न च तत् प्रेत्यो नो इह हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. Chapter 18, conclusion, the perfection of renunciation. Arjuna Vacha, Sannyasasya Mahavaho Tattvamichchami Veditum Tyagasya च ऋषिकेश पृथक्केशी निषूदना. श्री भगवान वाचा कम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्रहुस्त्यागं विचक्षणः त्याज्यं दोषवत् इति एके कर्म प्राहुर्मनीषिणः यज्ञादानतपकर्म न त्वाज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तम
त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञादान तप कर्म न त्वाज्यं कार्यमेव तज्जज्ञो धनं तपश्चैव पवनामि मनीषिणाम् एतानि अपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मत्तमुत्तमम् नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागस्तामसः प्रकीर्तितः दुःखम् इति एव यत्कर्म काय क्लेशभयत् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमिति एव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्याग सात्विको मतः न द्वेष्टि अकुशलं कर्म कुशलेन अनुसज्जते त्यागी सत्त्वा समाविष्टो मेधावी छिन्न संशयः न हि देहभृतं साख्यं त्यक्तुं कर्माणि शेषतः यस्तु कर्मफलत्यागी सत्ये गीते अभिव्यविधीयते अनिष्टमिष्टमिश्रं च त्रिविधं कर्मणः फलं भवति त्यागिनं प्रीत्य न तु सन्न्यासिनं क्वचित् पञ्चैतानि महाबाहो कारणं निबोध मे सांख्ये कृतन्ते प्रोक्तानि सिद्धये सर्वकर्म कारणं सिद्धये सर्वकर्मणाम् अधिष्ठानां तथा कर्ता करणं च पृथग्विरां विविधश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीरवान् मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सर्ति कर्तारम् आत्मानं केवलं तु यः पश्यति अकृत् बुद्धित्वान् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञात त्रिविध कर्म चोदना करणं कर्म कर्तेति त्रिविध कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोच्यते गुणसंख्यानि यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावम् अव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विधिसात्विकं पृथक्त्वेन तु यज्ञानं नानाभावन् पृथग्वदान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्यराजसं यत्तु कृत्स्नवदेकस्मिन् कार्ये शक्तं अहैतुकं यत् अतत्वार्थवदल्पं च तत्तामसम् उदाहृतं नियतं सङ्गरहितम् आरागद्वेषिताकृतं फलप्रेम्सुना कर्म यत् सात्विकमुच्यते यत्तु कामेप्सुनः कर्म सहङ्कारेण वा पुनः क्रियते बहुलाद्यासां तद्राजसम् उदाहृतम् अनुबन्धं क्षयं हिंसम् अनपेक्ष्य च पौरुषं मोहात् आरभ्यते कर्म यत् तामसमुच्यते मुक्तसङ्गोऽहं वादी धृत्युत्साह समन्वितः सिद्ध्य सिद्ध्योर्निर्विकैर कर्ता सात्विकमुच्यते राग कर्म फलप्रेप्सोर् लुब्धो हिंसात्मको शुचिः हर्ष शोकन्विता कार्था रजस प्रकीर्तितः अयुक्तः प्रकृत स्तब्ध सातो नैष्कृतिको लसः विशदी दीर्घसूत्री च कर्ता तामसमुच्यते बुद्धेर्भेदं दतेष्विव गुणात् त्रिविधं शृणु प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभयो बन्धं मोक्षं च यावेति बुद्धिः स पार्थ सात्विकी योगधर्मम् अधर्मं च कार्यं चाकार्यमेव च अया तावत् प्रजानाति बुद्धिः से पार्थ राजसी अधर्मं धर्ममिति या मोनिते तमसा वृथा सर्वार्थान् विपरीतं च बुद्धिः स पार्थ तामसी धृत्यायया धारयते मन प्राणेन्द्रिय क्रियाः योगेन व्याभिचारिण्य तृतीय से पार्थ सात्विकी यया तु धर्म कामर्तान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी तृतीय स पार्थ राजसी योग स्वप्नं भोयं शोकं विषादं मदमेव च न विमुच्यन्ति दुर्मेध तृतीय स पार्थ राजसी सुखं त्रिविधं शृणु मे भरतर्षभाभ्यासात् रमते यात् दुःखान्तं स निगच्छति यत्तदग्रे विषम् इव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्म बुद्धि प्रसादजं विषयेन्द्रिय संयोगात् यत्तद् अग्रे मृतोपमं परिणामी विषम् इव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालयस्य प्रमादोत्तं तत्तामसम् उदाहृतं न तदस्ति पृथिव्यं वा दिवि देवेषु वा पुनः सत्त्वकं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्रह्मण क्षत्रिय विषं शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमोदमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजं शौर्यं तेजोधृति दाक्ष्यं युद्धे चाप्यपलायनं दानम् ईश्वरभावश्च क्षुत्रं कर्म स्वभावजम्
कृषि गोरक्ष वाणिज्यं वैश्यकर्म स्वभावजं परिचार्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्माणि अभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दन्ति तच्छृणु यथा प्रवृत्तिर्भूतानां येन सर्वम् इदं ततं स्वकर्मणा तम् अभ्यार्च्य सिद्धिं विन्दति मानवाः श्रेयान् स्वधर्मो विगुणः परधर्माचरणोस्थितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भ हि दोषेण धूमेनाग्नेरिवावृताः असक्त बुद्धि सर्वत्र जितात्मा विगत स्पृह नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव यो कौन्तेय निष्ठज्ञानस्य या परा बुद्धिविशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्ददीन् विषयान् त्यक्त्वा रागद्वेषो विदुष्य च विविक्तसेवी लघ्वाशी यथा वा कायमानसः ध्यानयोगो परो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शन्तु ब्रह्मभूयाय कल्पते ब्रह्मभूता न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्ते लभते परम् भक्त्या मामभिजानाति यावन्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तद् अनन्तरं सर्वकर्माणि अपि सदा कुर्वणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् उपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वम् अहङ्कारं न श्रोष्यसि विनाङ्क्षसि यदहङ्कारमाश्रित्य न योत्सेति मन्यसे मिथ्यै स व्यवसायस्ते प्रकृति स्वाम्योक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि अन्मोहात् करिष्यसि अवशोऽपि तत् ईश्वरः सर्वभूतानां हृदये अर्जुना तिष्ठति भ्रामयान् सर्वभूतानि यन्त्ररूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमज्ञातं गुह्यतरं मया विमर्शैतदशेषेण यत्येषासि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे धृतमिति ततो वक्ष्यामि ते हिरं मन्मना वा मद्भक्तो मद्याजी मां नमस्कुरु मामे वैशि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाश्रूषुषवे वाच्यं न च मां योऽभ्यसूयति या इदं परमं गुह्यं मद्भक्तेषु विराशति भक्तिं मयि परां कृत्वा मामे वैशिति संशयः न च तस्मात् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्य प्रियतरो भुवि अद्येस्य ते च इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावान् शूयश्च शृणुयादपि यो नरः सोऽपि मुक्तसुबल्लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चित् एतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चित् अज्ञानसम्मोह प्रणस्तस्ते धनञ्जय अर्जुनोवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादं मया च्युता सुतोऽस्मि गता सन्देहे करिष्ये वचनं तव संजय उवाच इति अहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम् अश्रोषम् अद्भुतं रोमहर्षणम् यसा प्रसादात् श्रुतवान् एतद् गुह्यम् अहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संस्मृत्य संवादमिमम् अद्भुतं केशवार्जुनयो पुण्यं करिष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपम् अति अद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर् ध्रुवनीतिर्मतिर्मम हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे Hare Krishna. So we completed the recitation of Bhagavad Gita, 700 verses. And now we'll do Harinam Sankirtan for about 8 minutes. And we will end at 7 p.m. We've already done chanting in the beginning of the session. So we'll just do Harinam Sankirtan for 8 minutes and end at 7 o'clock. So thank you very much. Nama Om Vishnu Padaya
कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी इति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यादिशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधर श्रीवासादि गौरा भक्ता वृंदा हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे गोविंद जय जय गोपाल जय जय राधा रमण हरि गोविंद जय जय गोविंद जय जय श्री गोपाल जय जय राधा रमण हरि गोविंद जय जय हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे जय गौरनिताय जय गौरनिताय जय गौरनिताय जय गौरनिताय जय जय जगन्नाथ जय बलदेव जय सुभद्रा जय जय सुदर्शन जय बालगोपाल जय बालगोपाल जय बालगोपाल जय बालगोपाल जय गुरु परंपरा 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 जय षड्गोस्वामी जय षड्गोस्वामी जय षड्गोस्वामी जय षड्गोस्वामी जय राधा कृष्णचंद्र राधा कृष्णचंद्र राधे राधे जय राधा माधव राधे जय राधा रास बिहारी राधा रास बिहारी राधे जय राधा गोपीनाथ राधा गोपीनाथ राधा गोपीनाथ राधे राधे जय राधा गिरिधारी राधे जय जय प्रभुपाद जय जय गुरुदेव
Jaya Jaya Gurudev Nitai Gaura Hari Bol, Gaura Hari Bol, Gaura Hari Bol Nitai Gaura Hari Bol, Nitai Gaura Hari Bol, Hari Bol, Hari Bol, Hari Bol. श्री हरिनाम संकीर्तन की जय, श्री श्री राधा दामोदर भगवान की जय, श्री श्री यशोदा दामोदर भगवान की जय, श्री श्री हरिनाम प्रभु की जय, जगत गुरु श्रील प्रभुपाद की जय, श्रील गुरुदेव की जय, अनंत कोटि गौर भक्त वृंद की जय, निताय गौर प्रेमानंदे, हरि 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 बोल. हरे कृष्णा. So I like to thank Vasanta Mataji, Vrishabhanu Kanya Mataji, Chaya Mataji, Gayatri Mataji, Munish Prabhuji, Navakishori Mataji, Madan Mohan Anand Prabhuji, Lata Swami Mataji, Sudha Saxena Mataji, Anjana Sharma Mataji, Nisha Mataji, for very kindly staying till the end of the session. So very, very grateful to all of you. Vancha kalpatharubhyascha kripa sindhubhyevacha patitanam pavanebhyo vaishnavebhyo namo namah. Ananta Koti Gaura Bhakta Vrinda ki jai, Nitai Gaura Premanande, Hari Hari Bol. Hare Krishna. So thank you all very much. Everyone can unmute themselves now. So if anyone wants, you may just share the experience of reciting so many prayers. So I'm sure Guru and Gauranga will be pleased with our endeavor to chant and hear these wonderful prayers. So thank you very much. Hare Krishna. If anyone wants to share anything, we can hear from you all. Otherwise, we can end this. Hare Krishna Mataji. सबसे पहले आपको बधाई हो. Krishna Mataji. Hare Krishna Mataji. Thank you so much. Hare Krishna. I cannot hear anyone properly. Thank you so much, Mataji. Hare Krishna. Everybody wants to talk same time, so how can you hear? Thank you. Hare Krishna. So we ended on time at 7 o'clock. There was a plan. Thank you, Nisha Mataji. Hare Krishna. हम भी कम से कम थोड़ी बहुत मालाएं कर पाए. आशीर्वाद दो हमको भी कि हम अच्छी मालाएं कर पाए. Hare Krishna. Thank you. I need blessings from all of you. So we can nicely do this on every Ekadashi. At least the next Ekadashi also, which falls in the Damodar month, we can recite other prayers like Kunti Maharani's prayers, Arjuna's prayers. Like that, we'll pick some prayers from Bhagavatam and then we'll recite. So I request all the devotees, it's only because of your cooperation that we're able to do this very nicely. So thank you all for inspiring and encouraging me. Hare Krishna. Hare Krishna Mataji. Thank you so much. Thank you so much. Jagat Guru Srila Prabhupada. Thank you so much. It was very nice. Thank you, Mataji. Thank you so much. Hare Krishna. Thank you. Hare Krishna. Thank you, Mataji. Thank you so much, dear devotees. Thank you very much. So, can we end the session now? Jagat Guru Srila Prabhupada ki jai. दिवाली का सबको प्रणाम. Hare दिवाली. शुभकामनाएं माताजी. Happy Thank you so much. Hare Krishna. Jagat Guru Srila Prabhupada ki jai. Grantraj Srimad Bhagavad Gita ki jai. Grantraj Srimad Bhagavatam ki jai. Grantraj Sri Chaitanya Charitamrta ki jai. Shri Shri Radha Damodar Bhagwan ki jai. Yashoda Damodar Bhagwan ki jai. श्री कार्तिक दामोदर मास की जय. श्री रमा एकादशी महामहोत्सवा की जय. अनंत कोटि गौर भक्त वृंद की जय. निताय गौर प्रेमानंदे. हरि हरि. थैंक यू. हरे कृष्णा. एकादशी. हरे कृष्णा. थैंक यू. मेधाविनी माता की जय. Thank you, Mataji, for 3 hours association. हरे कृष्णा. माता जी की जय हो. अनंत कोटि गौर भक्त वृंद की जय. निताय गौर प्रेमानंदे. हरि हरि. हरे कृष्णा. थैंक यू very much. Mataji, hats off to you. Your stamina is very nice, Mataji. Thank you, Mataji. Please bless me that So loudly and so this very clearly. nicely. I'm just impressed, Mataji. Little bit enthusiasm may I get from you. Mataji, please bless me. It's all the mercy of Guru and Gauranga. So we'll do it, Mataji. Every Ekadashi we will do it. And it will be a very blissful experience for all of us. Thank you, Mataji. Hare Krishna. Dandat Pranam.